इदानीं अस्माभिः तत्र सिलबस् अनुसारेण यद्दृष्टं पूर्वं यत्पर्यन्तम् अस्माभिः दृष्टमस्ति गतसत्रे मीमांसायाः विषये कर्मविषयः धर्मविषयो वा यज्ञविषयो वा यथा उक्तमपि एकमेव विषयं सः बोधयति वेदोक्तकर्मणाम् अनुष्ठानं वेदोक्तमार्गेण श्रेयःप्राप्तिः इत्यर्थः कुत्रचित् कर्मशब्दः प्रयुज्यते कर्मकाण्ड इति धर्मजिज्ञासा इति सूत्रे एव वर्तते एवं वेदाः यज्ञार्थमपि प्रवृत्ताः इत्युक्त्वा यज्ञ सेण्ट्रालिटी आफ् रैट् फ्रम् द वेदस् एतत् अस्माभिः दृष्टं तत्र इष्टं पूर्तं दत्तम् इत्यादिषु वृक्षारोपणं तटाकोद्धारः इत्यादयः एवं व्रताः अपि एवं एतानि स्थूलरूपतया दृष्टानि इतः परम् आफ्टर् लैफ् नान् मोक्ष आफ्टर् लैफ् इति तैः दत्तमस्ति परा प्रवृत्तिः इति तत्र सैकल् आफ् बर्त् अण्ड् डेत् इति तैः निर्दिष्टं मया तद्विषये यद्यपि भगवद्गीतायामपि एतद् उक्तमस्ति तत् ब्रह्मसूत्रे यथा विवृतं तेन मार्गेण किञ्चित् परिचयं कारयामि एवमस्ति कश्चित् कर्मणा किञ्चित् शरीरं स्वीकरोति तस्य शरीरस्य पातानन्तरं मरणानन्तरं तस्मात् शरीरात् आत्मा उत्क्रम्य बहिर्गच्छति गमनकाले यदि सः पुण्यकृत् भवेत् वेदोक्त यज्ञादिकम् अनुष्ठितवान् स्यात् तर्हि सः स्वर्गादिकं लब्ध्वा तत्र फलम् अनुभूय पुनः द्वितीयं जन्म लभते इति श्रुतौ दृश्यते तच्च पञ्चाग्निविद्यायाम् अस्माभिर्दृष्टं गीतायां ब्रह्मसूत्रे च तद्यथोक्तं तदपि किञ्चित् तस्यैव उपोद्बलनाय दृढीकरणाय अत्र किञ्चित् दृश्यते तत्र ब्रह्मसूत्रे एवम् एकं सूत्रमस्ति अतश्च अयनेपि दक्षिणे दक्षिणायनमृतस्य मोक्षप्राप्तिः अस्ति वा न वा इति सन्देहः विचार्यते तत्र दिवा च शुक्लपक्षश्च इत्यादिषु अर्चिरादिमार्गस्य प्राशस्त्यमुच्यते अर्चिरादिमार्गस्तावत् अन्हि शुक्लपक्षे उत्तरायणे संवत्सरे एवं रूपेण विभिन्न अभिमानदेवताभ्यः द्वारा मोक्षं गच्छति इत्युच्यते तत्र अतः दक्षिणायनस्य निन्दितत्वात् अप्रशस्तत्वात् तत्र मृतस्य मोक्षः भवति वा न वा इति विचार्यते तत्रापि शक्यते मोक्षः अस्ति इत्येव सिद्धान्तः क्रियते तत्र ब्रह्मसूत्रेषु एवं विचारः दिवा च शुक्लपक्षश्च इति एतत् अब्रह्मविद्विषयम् इति एतत्तु अब्रह्मविद्विषयम् इति पूर्वाधिकरणे एव स्थितत्वात् कथमस्याः शङ्कायाः उत्थितिः इति चेत् तत्र किमस्ति इतः पूर्वम् एकस्मिन् अधिकरणे रात्रौ मृतस्य मोक्षः भवति वा न वा कुतः सन्देहः इति पृष्टे सूर्यरश्मि अनुसारेण अर्चिरादिमार्गे गच्छति इति उपनिषद् वदति अथ एतैरेव रश्मिः ऊर्ध्वम् आक्रमते इत्यस्ति तर्हि रात्रौ सूर्यरश्मेः अभावात् निशि मृतस्य मोक्षः न सम्भवति अर्चिरादिगतिः न सम्भवति इति सन्दिह्य तत्र एवं निर्धारितं निशि नेति चेन्न सम्बन्धस्य यावद्देहभावित्वात् इति इतः पूर्वस्मिन् सूत्रे तन्निर्णीतं यदा कदापि शरीरं पतति उपासकस्य अन्तिमं शरीरं यदा पतति ततः परं तत्र विलम्बो नास्ति मोक्षप्राप्तौ रात्रौ वा मरणं भवतु कृष्णपक्षे वा भवतु दक्षिणायने वा भवतु इत्यादि अत्र स्थाप्यते चतुर्थाध्याये द्वितीयपादे ब्रह्मसूत्रे एतद् विचार्यते तत्र पूर्वमेव यदि रात्रौ मृतस्य मोक्षः अवश्यमस्ति सूर्यरश्मयः तत्रापि सूक्ष्मरूपाः भवन्ति इत्येव तत्र निर्धारणं कृतं तर्हि पुनः एष प्रश्नः एव न उत्थाप्यः रात्रौ अस्ति चेत् तेनैव न्यायेन कृष्णपक्षमृतस्यापि दक्षिणायनमृतस्यापि मोक्षः अस्ति इति ऊहितुं शक्यते कुतः पुनः एकम् अधिकरणं पुनः एकं सूत्रं इति पृष्ट्वा किञ्चित् अधिकं कारणमस्ति तदर्थं विचार्य अत्रापि मोक्षोऽस्ति इति निर्धार्यते इत्येव तत्र विचारः तत्र दिवा च शुक्लपक्षश्च चेतत्तु अब्रह्मविद्विषयं ब्रह्मवित् नाम उपासकः यः ब्रह्म प्राप्स्यति तं विहाय अन्ये अब्रह्मविदः अब्रह्मविदां विषये दिवा शुक्लपक्षादीनां प्राशस्त्यमुच्यते अपि तु मोक्षगामिनः ब्रह्मविदः एते विघ्नाः न भवन्ति इति पूर्वाधिकरणे एव स्थापितत्वात् पुनः पुनः कुतः एषा शङ्का उत्थाप्यते इति पृष्ट्वा सत्यं
दक्षिणायनमृतस्य चन्द्रप्राप्तिश्रवणात् चन्द्रं प्राप्तस्य पुनरावृत्तिश्रवणाच्च एकं हेतुः एकः हेतुः किमुच्यते अथयो दक्षिणे प्रमीयते पितॄणामेवं यमानं गत्वा चन्द्रमः ससायुज्यं गच्छति इत्युच्यते तत्र तर्हि चन्द्रप्राप्तिः धूमादिमार्गेऽपि अस्ति अतः दक्षिणायने मृतस्य चन्द्रप्राप्तिः श्रुता इति कृत्वा चन्द्रं प्राप्तस्य पुनरावृत्तिः श्रूयते धूमादिमार्गेऽपि चन्द्रो अस्ति चन्द्रात् पर्जन्य पृथिवी पुरुषस्त्रियादिरूपेण पञ्चाग्नि क्रमेण पुनः जन्म भवेद्वा इति सन्देहस्य कारणमस्ति अतः एतद् अधिकं सूत्रम् द्वितीयं च कारणं भीष्मादीनां ब्रह्मविदाम् उत्तरायणप्रतीक्षा दर्शनाच्च इति द्वितीयं कारणं द्वितीयः हेतुरुच्यते भीष्मः महाज्ञानी अस्ति ब्रह्मविदस्ति सोऽपि मरणार्थम् उत्तरायणं निरीक्षन् आस्ता इति अस्माभिः दृश्यते महाभारते तर्हि भीष्मादि ब्रह्मविदामपि उत्तरायणस्य प्रतीक्षा यदि क्रियते तर्हि प्रायः दक्षिणायने मृतश्चेत् ब्रह्मप्राप्तिर्न स्याद्वा इति सन्देहः शक्यते इति दक्षिणायनमृतस्य न ब्रह्मप्राप्तिः इति अधिका आशंका यदा भवति तस्य समाधानार्थम् अतश्च अयनेपि दक्षिणे इति अयनेपि दक्षिणे मृतस्य दक्षिणायने मृतस्यापि इत्यर्थः पूर्वाधिकरणोक्तयुक्त्या अस्त्येव ब्रह्मप्राप्तिः युक्तिर्नाम यदा कदापि अन्तिमं शरीरं पतति ततः परम् अनुभोक्तव्यं कर्म नास्ति अतः विलम्ब एव नास्ति झटिति ब्रह्म प्राप्नोत्येव उत्तरक्षणे ब्रह्मप्राप्तिः भविष्यत्येव एतत् उपनिषदि छान्दोक्ये स्पष्टमुक्तं तस्य तावदेव चिरं यावन्न विमोक्ष्ये अथ सम्पत्स्ये इति तावदेव विलम्बः भवति यावता अन्तिमं शरीरमस्ति तद्यदा पतति ततः परं विलम्ब एव नास्ति इति स्पष्टमुक्तत्वात् तदेव पूर्वस्मिन् सूत्रे सम्बन्धस्य यावद्देहभावित्वात् इति सूत्रकारः वदति तेनैव न्यायेन रात्रौ वा मृतिर्भवतु दक्षिण कृष्णपक्षे वा भवतु दक्षिणायने वा भवतु तत्र तस्मात् विशेषो नास्ति अवश्यं झटिति ब्रह्मप्राप्तिरस्ति तर्हि अत्र यद् अधिकतया हेतुद्वयमुक्तं तस्य समाधानम् उच्यते चन्द्रं प्राप्तस्य पुनरावृत्तिवचनम् अब्रह्मविद्विषयं यः ब्रह्मविन्नास्ति तस्य विषये पञ्चाग्निविद्यानुगुणं चन्द्रं प्राप्य पुनर्निवर्तनम् अस्ति अपि तु मोक्षगामिनां तत् विरोधो नास्ति भीष्मादीनां तैः उत्तरायणप्रतीक्षा कृता इत्युक्तत्वं स्वच्छन्दमरणानां भीष्मादीनां तेषां तु कर्मणा शरीरं तिष्ठति इति नास्ति कर्म समाप्त्यनन्तरमपि यदा मरणम् इष्टं तदा मर्तुं ते शक्नुवन्ति तेषां कृते तत् शक्तिप्रदर्शनार्थम् उत्तरायणस्य प्राशस्त्यार्थं ब्रह्मप्राप्तिर्नाम आत्मनः स्वरूपं यथा अस्ति तथा तस्य अनुभवः संसारे तथा नास्ति आत्मनः स्वरूपं ज्ञानमयत्वम् आनन्दमयत्वम् आत्मनः स्वाभाविकं रूपम् अपि तु संसारे दुःखमये कश्चित् पतति तत्र काम क्रोध लोभ मोह मद मात्सर्यादयः दोषाः भवन्ति येभ्यः सम्पूर्णम् आनन्दम् अनुभवितुं न कोऽपि शक्नोति यदि कदाचित् भवति तदपि अनुस्यूतं न भवति स्थिरं न भवति अतः अत्यल्पं बहु विच्छिन्नं विघ्नैः अन्तरितम् इत्यादि दोषयुक्तत्वम् अस्मिन् तदर्थमेव संसारः बन्धः इत्युच्यते मुक्तिर्नाम अस्मात् बन्धः यदा निवर्तते तर्हि ततः परं क्लेशः न भवति इत्यर्थः स्वाभाविक तत्र सम्पद्य आविर्भावः स्वेन शब्दात् इति ब्रह्मसूत्रे व्यासः सूत्रयति स्वस्य यथार्थस्वरूपस्य आविर्भावः मोक्षः इति सूत्रे उक्तम् आत्मनः अष्टौ गुणाः उच्यन्ते तदपि प्रजापति विद्या इति काचिदस्ति दहरविद्याया प्रजापतिः इन्द्रं विरोचनं च बोधयति तत्र एवम् उक्तं जीवात्मस्वरूपे अपहतपाप्मा विजरः विमृत्युः विशोकः विजिघत्सः अपिपासः सत्यकामः सत्यसङ्कल्पः आत्मा इति गुणाष्टकम् आत्मगुण अष्टावात्मगुणाः इत्युच्यन्ते तेषां सर्वेषाम् आविर्भावः यदा भवति तदेव ब्रह्मप्राप्तिः इत्युच्यते तस्मिन् समये जीवात्मा परमात्मनः अनुभवं करोति अग्रे तदपि आनन्दमीमांसा इति उपनिषदि उच्यते आनन्दे बहूनां तत्र तारतम्यं भवति अस्मिन् लोके
अपि तु मोक्षे आनन्दे तारतम्यं नास्ति। ब्रह्मानन्दः जीवात्मनामपि भवति। तत्र स एको ब्रह्मण आनन्दः इति स एको मानुषानन्दः इत्यारभ्य मनुष्यगन्धर्वाणां देवगन्धर्वाणां पितॄणां देवानाम् इन्द्रस्य बृहस्पतेः प्रजापतेः इत्यादीनां एकैकस्मात् पूर्वपूर्वस्मात् उत्तरोत्तरस्य शतं शतवारम् आधिक्यम् उच्यते। ते ये शतम् इत्यादि तस्य अन्तिम काष्ठारूपः स एको ब्रह्मण आनन्दः इति। तत्र श्रोत्रियस्य च अकामः तस्य इति श्रुतिर्वदति। यः आनन्दः परब्रह्मणः अस्ति निरतिशयः, यस्मात् अतिशयितम् अधिकं किञ्चित् नास्ति, तादृशप्राप्तिः अस्यापि भवति। अतः उभयोरपि अष्टौ गुणाः अवश्यं भवन्ति। अपहतपापत्वादि अष्टौ गुणाः। तत्र क्षुत् नास्ति, पिपासा नास्ति, शोकः नास्ति, मोहः नास्ति, मरणं नास्ति, जरा नास्ति इत्यादि उच्यते। अपि तु अस्मिन् संसारे यावता शरीरयोगः अस्ति एते सर्वे भवन्ति, एते दोषाः सन्ति। अतः दोषनिवृत्तिः अनिष्टनिवृत्तिरेव इष्टप्राप्तिः। तच्च ब्रह्मप्राप्तिः मोक्षः इत्युच्यते। कर्म अत्यन्तक्षयो मोक्षः इति अन्योपि तस्य अन्यदपि लक्षणं दृश्यते। अतः आत्मा यथा स्यात् तथा यदा भवति तर्हि तदेव ब्रह्मप्राप्तिरिति मोक्षः इति अपवर्गः इति स्वरूपे अवस्थानम् इति स्वस्वरूप आविर्भावः इति विभिन्नशब्दैः शास्त्रे उच्यते। अतः यतः परं पुनः जन्म नास्ति। तदेव गीतायामपि वक्ष्यते। तत्र गीताश्लोकम् अत्र मया तदर्थमेव उपयुक्तमस्ति। ननु यत्र काले तु अनावृत्तिम् आवृत्तिं चैव योगिनः। अष्टमाध्याये गीतायां 3 श्लोकेषु एतदुच्यते। केषाञ्चित् अनावृत्तिः, अन्येषाम् आवृत्तिः। आवृत्तिर्नाम जन्ममरणचक्रे पुनः पतनम्, अनावृत्तिर्नाम यस्मात् बहिर्गमनं, पुनः जन्म नास्ति, अतः मरणमपि नास्ति। यत्र काले तु अनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि पुरुषर्षभ। अर्जुनाय कृष्णः उपदिशति। अग्निः ज्योतिः अहः शुक्लः षण्मासाः उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः। एतत् अर्चिरादिमार्गः इत्युक्तः। धूमो रात्रिस्तथा कृष्णः षण्मासाः दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते इत्यस्ति। योगं कुर्वाणोऽपि योगे सिद्धोऽपि धूमादिमार्गे गच्छन् पुनः निवर्तते। निवर्तते नाम द्वितीयं जन्म लभते। एवं जन्ममरणचक्रे पतति इत्यर्थः। शुक्लकृष्णे गतिः ह्येते जगतः शाश्वते मते। शुक्लगतिः कृष्णगतिः इत्यनयोः नाम अस्ति। मार्गयोः अनयोः एते जगतः शाश्वते मते। एकया याति अनावृत्तिम् अन्यया आवर्तते पुनः इति एवं मार्गद्वयम् उपदिष्टं। पञ्चाग्निविद्यायामपि एतद्विषये प्रश्नः आसीत्। वेत्थवा देवयानस्य पितृयानस्य व्यावृत्तिम्। अनन्तरम् एवमपि पृच्छ्यते अस्मिन् प्रकरणे अर्चिरादिगतिः धूमादिगतिः इत्येते द्वे गति तत्र योगिनः प्रतिस्मर्येते स्मार्ते चैते इति अन्यदपि सूत्रमस्ति अस्मिन् अधिकरणे दक्षिणायनाधिकरणे। तत्र कारणम् एवम् उच्यते। न तु मुमूर्षतां कालविशेषः अभिधीयते अपि तु येषां मार्गाणां विषये चिन्ता कार्या। नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन इति उत्तरस्मिन् श्लोके दृश्यते इति उपसंहारात्। यत्र काले त्वनावृत्तिम् इत्यस्य यत्काल अभिमानि देवताभिः अतिवाहितः ब्रह्म प्राप्नोति तं मार्गं वक्ष्ये इत्येव अर्थः। अतः योगिनः गतिद्वय विधानार्थः अयं संरम्भः। योगिनां मार्गद्वयम् अस्ति। एकं पुनरावृत्तये कल्पते, अन्यत् अपुनरावृत्तये शाश्वतमोक्षप्राप्तये भवति। मोक्षस्यैव ब्रह्मप्राप्तिः इत्युच्यते। तत्र एवम् अष्टमाध्याये पूर्वमपि किञ्चित् श्लोकं विद्यते। आ ब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य कौन्तेय पुनर्जन्म न विद्यते इति। ब्रह्मलोकपर्यन्तं ब्रह्माण्डान्तर्वर्ति यद्यदस्ति तत्सर्वं तत्रत्याः जनाः बद्धाः इत्युच्यन्ते, संसारिणः इत्युच्यन्ते। तेषां पुनरावृत्तिरस्ति। आ ब्रह्मभुवनात् ब्रह्मलोकपर्यन्तं लोकाः तत्रत्याः जनाः। लोकशब्दः जनेपि वर्तते। लोकस्तु भुवने जने इत्यमरः। अतः तत्रत्यानां तत्र वर्तमानानां जीवानां पुनरावृत्तिरवश्यमस्ति। मामुपेत्य तु कौन्तेय अपि तु ये परं ब्रह्म प्राप्नुवन्ति, परब्रह्मभूतं पुरुषोत्तमं वासुदेवं ये प्राप्नुवन्ति, मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते।
अन्यच्च अव्यक्तः अक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम मम परमं स्थानं किञ्चिदस्ति तद्विष्णोः परमं पदम् इति श्रुतिर्वदति तादृशस्थानं ये गच्छन्ति यं प्राप्य न निवर्तन्ते तद्धाम परमं मम अन्यत्रापि दृश्यते इदं ज्ञानम् उपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च इति सृष्टिकाले पुनः न सृज्यन्ते प्रलयकाले तेषां नाशः प्रसङ्गो नास्ति ये तमेव प्राप्ताः तदर्थमेव ब्रह्मप्राप्तस्य अनन्तरं क्लेशादिकं नास्ति पुनः जन्मादिकं नास्ति इत्युच्यते अत एव अनयोर्भेदोऽप्यस्ति धूममार्गः धर्मार्थकाम रूप त्रिवर्गस्य विषये ये प्रयतन्ते तेषां कृते अस्ति ये तावत् अपवर्गभूत मोक्षविषये प्रयतन्ते तत्र सिद्धानां ब्रह्मप्राप्तिः अपनुरावृत्तिः इत्युच्यते इतः परं परलोकास् इति किञ्चित् तत्र एतत् इंग्लिश् मध्ये यदस्ति तत्सर्वं सिलबस् गतमस्ति सिलबस् मध्ये एते तत्र शब्दाः प्रयुक्ताः परलोक इति विषये यस्मिन् लोके वयं सर्वे वसामः भूलोके इतोपि भिन्नाः लोकाः सन्ति इति ये अभ्युपगच्छन्ति तेषाम् आस्तिकाः इति नाम अस्ति आस्तिकैः परलोकः अभ्युपगम्यते आत्मा परमात्मादयः अभ्युपगम्यन्ते तर्हि कर्माप्यनुग अभ्युपगम्यते कर्मकारणेनैव भेदः भवति विभिन्नप्रकारक इच्छा भवति विभिन्नपुरुषार्थान् प्रति प्रयत्नादिकं प्रचलति तथा तैः अस्मात् लोकात् व्यतिरिक्ताः भिन्नाः अन्येपि लोकाः इष्यन्ते परशब्दस्य अन्यः इत्यर्थः अन्योपि लोकोऽस्ति तत्र उपर्यप्यस्ति नीचैरप्यस्ति भूलोकस्य उपर्यपि लोकाः सन्ति परलोकाः नाम नीचैरपि परलोकाः भवन्ति अतः चतुर्दशभुवनात्मकम् अण्डम् इति शास्त्रेषु उच्यते चतुर्दशभुवनानि सन्ति तस्य ब्रह्माण्ड इति शब्दः अण्डम् इति यदुच्यते तत्र यः अधिपति सः ब्रह्मा इत्युच्यते ब्रह्मणः स्थानादारभ्य यदस्ति तत् ब्रह्माण्डम् इति भूलोक इतः उपरि भुवर्लोक स्वर्गलोक जनोलोक महोलोक तपोलोक ब्रह्मलोकः अत्र ब्रह्मलोकशब्दः चतुर्मुखस्य स्थानं वदति ब्रह्मप्राप्तिस्तावत् तस्मात् उपरि अस्ति ब्रह्माण्डात् उपरि भवति तस्य अप्राकृतलोकः वैकुण्ठं परमपदम् इत्यादि शब्दः प्रयुज्यते अयोध्या अपराजिता इत्यादि श्रुतिषु तस्य नाम उच्यते एवं उपरि लोकाः सन्ति अतल वितल सुतल महातल रसातल तलातल पातालाः इति नीचैः भवन्ति अतः मध्ये तिष्ठति भूलोकः ऊर्ध्वम् अधश्च गतयः भवन्ति ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्थाः अधो गच्छन्ति तामसाः इति गीतायां सात्विकराजसतामसभेदेन जनानां गतयः उच्यन्ते यत्र येषां यादृश अनुभवः दुःखानुभवः दुःखसुखमिश्रितानुभवः सुखानुभवः इति भेदः भवति सुखदुःखम् अतीत्य आनन्दानुभवः परमपदे वैकुण्ठे भवति तच्च मोक्षः इत्युच्यते परलोकाः सन्ति इति आस्तिकानां धारणा इत्येकः अंशः ज्ञातव्यः तेषु परलोकेषु मध्ये एतैः विशिष्य पितृलोकः पुन्नाम नरकः इत्याद्यपि तत्र निर्दिष्टं सिलबस् मध्ये अतः पितॄणां लोकः इति कश्चित् विशिष्य वर्तते नीचैरस्ति यमः पितॄणाम् अधिपतिः यमस्य आधिपत्ये पितरो नाम देवताः सन्ति ते सर्वेषां कृते स्वस्वसन्तति अभिवृद्धये ते अनुग्रहादिकं कुर्वन्ति ते कुपिताश्चेत् तेषां निग्रहेण शापेन तत्र सन्ततौ क्लेशादिकं भवति इति शास्त्रेषु दृश्यते अतः पितॄणां चिरलोकलोकानाम् आनन्दः इति आनन्दमीमांसायाम् एवम् उक्तं मनुष्यानन्दात् शतगुणाधिकं मनुष्यगन्धर्वाणाम् आनन्दः तेषाम् आनन्दादपि शतगुणितं देवगन्धर्वाणाम् आनन्दः ततोपि शतगुणितं पितॄणां चिरलोकलोकानाम् आनन्दः इत्यादि श्रुतौ प्रदृश्यते अतः पितॄणां कश्चन लोकः विद्यते स्थानम् अस्ति तत्र स्थित्वा ते स्वस्व सन्तति अभिवृद्धये तेषां श्रेयसे योगक्षेमाय च ते अधिकृताः सन्ति ते प्रीताश्चेत् अनुग्रहं कुर्वन्ति तेषां यदि पूजादिकं न क्रियते श्राद्धादिकं न क्रियते तत्समये तेषां कोपेन
तत् सन्ततिगतानां क्लेशादिकमपि लोके भवति इति येषां स्वस्वसन्ततेः योगक्षेमनिर्वाहार्थम् अधिकृताः पितरः इत्युच्यन्ते तेषां लोकः पितृलोकः इति। तत्र नरकमध्ये च कश्चन एवम् उक्तः विद्यते। पुत् नाम नरकः, पुन्नाम्नः नरकात् इति। पुम् इत्यपि उच्यते कुत्रचित्, पुंनाम्नः नरकात् इति। पुन्नाम्नो नरकात् इत्यत्र यस्मात् पितॄणाम् उत्तारणम् अस्माभिः कार्यं, केनचित् पिण्डोदकादयः पितॄणां प्रति न दीयते तर्हि ते पितरः स्वस्वभागैः वञ्चिताः भवन्ति, तेषां स्वस्वभागः न लब्धाः भवन्ति। तर्हि तेषां कुत्रचित् स्थाने निरीक्षा क्रियते, कदाचित् कश्चित् तस्मिन् वंशे उत्तरत्रापि आगत्य तान् तारयिष्यति वा इति। नाम तेषाम् आनन्दस्तु विद्यते, तेषां तृप्तिर्नास्ति यावता तत् वंशस्थाः सर्वे सन्मार्गे न भवन्ति। सन्मार्गकाः सन्ति चेत् ते तृप्ताः भवन्ति, यदि अनुयायिनः सन्मार्गे न सन्ति तर्हि तेषां क्लेशादिकं भवति। तर्हि तादृशक्लेशकर्तॄणां पुत्नाम्नः नरके यातनादिकं भवति। अपुत्राणां यातनास्थानं पुन्नाम नरकः इति कुत्रचित् पुराणेषु दृश्यते। यस्य पुत्रादिकं नास्ति, पुत्र नास्ति चेत् दौहित्रास्ति चेदपि कार्याणि कर्तुं शक्यानि। पिण्डोदकदानं केनापि न क्रियते चेत् तादृशानां यातना भवति, दुःखवेदना दुःखानुभवः भवति। तत्र स्थानं, नरकशब्दस्य अर्थः नरकं न्यरकं नि अरकम् इति विभक्तव्यं, नीचैर्गमनम् इति यास्केन निरुक्तं विद्यते। अतः दुःखम् अनुभवन्ति इत्यर्थः यत्र कुत्रापि सन्तु। सम्बन्धो नाम एवमस्ति, देवानाम् एतदर्थमेव ते सृष्टाः। अग्रे वक्ष्यामि, पितॄणां विषये बहु ज्ञातव्यमस्ति, अतः तद्विषये अग्रे वक्ष्यामि। तत्र गरुडपुराणे बहु विस्तरेण एतदुक्तं। सम्बन्धः द्विप्रकारः। यः आत्मा अस्मात् शरीरात् गतः तस्य साक्षात् सम्बन्धो नास्ति, आत्मनोर्द्वयोर्मध्ये कुत्रापि सम्बन्धो नास्ति, अपि तु शरीरप्रयुक्तमेव सम्बन्धः भवति शरीरे वर्तमानकाले। तदनन्तरं ये यत्र कुत्रापि स्वकर्मानुगुणं दुःखसुखानुभवार्थं स्वर्गादि वा नरकादि वा गच्छन्ति तेषां प्रतिनिधयः भवन्ति पितृलोके, तेषां पितृदेवताः इति नाम। पितृदेवताः योगक्षेमं पश्यन्ति, साक्षात् ये पितरः आसन् ते न पश्यन्ति। इदानीं कश्चन कस्यचित् पुत्रः अस्ति, तस्य पिता आसीत्, पिता मृतः, तर्हि यः पिता मृतः स एव तस्य पुत्रस्य योगक्षेमं न ज्ञास्यति, तस्य ज्ञानस्य शास्त्रे तथा प्रमाणं नास्ति। यस्य कस्यापि मृतस्य यदा कर्म क्रियते, दाहादिकम् अन्त्येष्टि नाम कर्म क्रियते, तद्वारा तेनैव गोत्र शर्म संबंध युक्तः कश्चन प्रतिनिधि पितृलोके जायते। एतस्मात् तत्र स्थितानां देवानाम् एतद्विषयकं ज्ञानं सम्भवति। अनन्तरं तत् सम्बन्धं ते अग्रे अनुग्रह निग्रह रूपैः अभिवर्धयन्ति। तदर्थमेव सर्वत्र श्राद्धेषु पितृपितामह प्रपितामहानां वसु रुद्र आदित्य रूपाणां गोत्रस्थानां शर्मणां निर्देशेनैव आवाहन पूजन तर्पण पिण्डदानादिकं क्रियते। अतः तस्यैव साक्षात् नास्ति, तस्य प्रतिनिधिर्भवति, स तावत् तद्वंशेन सम्बन्धं रक्षति। तदेव प्रवरस्यापि अर्थः। कस्यचित् गोत्रमस्ति, गोत्रे प्रवरः किञ्चित् उच्यते। ऋषीणाम् अनुस्यूततया कस्मादनन्तरं कः आगतः, कस्मिन् सन्ततौ अहमिदानीं जातः इति यस्य कस्यापि सा सम्बन्धः ज्ञातव्यः, तस्य प्रवरः इत्युच्यते। तत्र प्रवरे ये ये ऋषयः सन्ति पूर्वजाः, तेषामपि ईदृशं ज्ञानशक्त्यादिकम् अस्ति। अतः ते पितृलोके तेषां प्रतिनिधिभूत्वा केचन भवन्ति, त्रिपुरुषं ते तत्र तिष्ठन्ति। तदेव अग्रे वक्ष्यामि। ते एतत् पश्यन्ति इत्यर्थः। अपि तु अस्य संसारकाले यद्यत् तेन साकं सम्बन्धः आसीत् अन्येषां, यद्यत् तत्र सञ्जातं तत्सर्वं विषयं तैः ज्ञायते इत्यर्थः। It is whatever transpired between the two related people, one as a son and another as a father, let us say, during their common period when both were alive, entire thing gets, this information gets transferred to the representative. There are representatives only for every person, every vamsha.
but with those specific identity, Gotra, Sharma, and relationship. One could be father, grandfather, or great grandfather. Up to 3 generations, this is maintained. And up to those 3 generations, we need to please them daily. So that is how Shraddhadi, the Kriyas are ordained in the Veda. That concept has to be clarified. I am just anyway going to talk about this. Today we will anyway cover those. They have also mentioned further, this Punnama Narakaha Yatadartham Uktaha Yasmat Pratyavayah Asti Tari Tasmat Asmavi Shraddhaya Dva Akarane Bhitya Dosha Bhavishyati iti Bhitya Bhayam va Bhaktir va Tatra Karanam Sya Tari Shraddha Jananartham Shraddhaya Yat Kriyate Tat Shraddham Ityuchyate Shraddhena Yadisha Dosha na bhavanti Yadyapi सा एव साक्षात् नास्ति यः पूर्वं पिता आसीत् तथापि तत्काले तेन यद्यदस्माभिः साकं संवृत्तं तत्सर्वं ज्ञायते एतैः देवैः पितृलोकस्थैः तैरेव सर्वम् अग्रे नयन्ति ते वंशस्य क्षेम योगक्षेमादिकं पश्यन्ति तद्विषये अत्र पुन्नाम नरकविषये किञ्चित् तत्र प्रमाणादिकं प्रदर्श्यते केवलं ज्ञानार्थं गरुडपुराणे प्रेतकाण्डः इत्यस्ति गरुडपुराणस्य पारायणमपि करणीयम् इत्युच्यते मृतस्य 10 दिनेषु 10 दिनात् पूर्वं तत्र पूर्वकाले एतत् क्रियमाणम् आसीत् गृहेषु अन्यसमये गरुडपुराणं न पठ्यते अपि तु तत्समये विशिष्य एतत् प्रेतकाण्डादिकं तत्समये पठनीयम् इत्यस्ति तदा एतत् ज्ञानं भवति किमर्थम् अस्माभिः क्रियादिकम् अनुष्ठीयते इति ज्ञातुं सौकर्यं भवति यस् sure and this is common for all same set of people can know. See, this is like you have so many files related to, let us say, various people, let us say in HR department kind of thing. There are 3 levels, 3 sets of people, Vasavaha, Rudraha, Adityaha iti. Te tavat Vasavah sarve Pritrinam Pratinidheya, Rudraha sarve Pitamahanam evam Prapitamahanam krite Adityaha iti bhavanti. Kitu tesha ekaikasya tattat vishayam sarvam jnatum shaktihi ज्ञानञ्च भगवतः अधिकाररूपेण दत्तमस्ति तैर्द्वारा एव भगवतः प्रीतिः कार्या अतएव देवरूपेण वा पितृरूपेण वा भगवान् अर्च्यते वेदोक्तकर्मसु तत्र देवपितृकार्याभ्यां न प्रमदितव्यम् इति श्रुतिर्वदति देवकार्याद्वा पितृकार्याद्वा न प्रमदितव्यं प्रमादः न कार्यः अनास्था न स्यात् त्यागः न स्यात् अवश्यम् अनुष्ठेयम् इति तत्र देवरूपेण अग्नि इन्द्रादयः भवन्ति पितृरूपेण वसुरुद्रादित्याः भवन्ति इत्यस्ति अतः ब्रह्मयज्ञप्रकरणे युक्तम् एतत् दैनन्दिनकार्येषु देवयज्ञः भवति पितृयज्ञः भवति मनुष्ययज्ञः भवति ऋषीणां कृते अतः प्रतिदिनं भगवतः तत्र हव्यकव्यभुक् एकस्त्वम् इति भगवतः हव्यं गृह्णाति हव्यं नाम हविः अग्नौ यद्दीयते देवान् प्रति तथैव कव्यम् इत्यस्ति कव्यं नाम स्वधा शब्देन युक्तं पितॄणां कृते अग्नौ दीयते अतः स्वाहा शब्देन अग्नौ दीयमानं हव्यं स्वधा शब्देन अग्नौ दीयमानं कव्यम् इति हव्य कव्यभुक् एकस्त्वं तत्र देवपितृरूपेण भगवान् एव प्रीतः भवति तेषाम् अन्तर्यामी सन् स एव नियमयति तैरपि स्वकार्यं कार्यम् अस्माभिरपि स्वकर्तव्यं निर्वहणीयम् उभयोरपि परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इत्युच्यते नास्ति नास्ति पृथक् नास्ति तत्र नीचैर्लोकाः ये भवन्ति तेषु बहु अवान्तरप्रदेशाः भवन्ति बहूनां तत्र स्थानानि भवन्ति उपर्यपि तथैव तत्र यक्षाणां गन्धर्वाणां देवयोनिषु मध्ये असुराः भवन्ति राक्षसाः भवन्ति पिशाचाः भवन्ति एवं बहवः अन्तर्विभागाः सन्ति ते सर्वे देवलोकः इत्युक्ते एकस्मिन् लोके एकप्रकारकाः एव सन्ति इति नास्ति अतः देवलोकेषु देवगणानां स्थानानि भवन्ति एतावत् पितृगणाः भवन्ति तेषाम् अधिपतिः यमः अस्ति इन्द्रः देवानाम् अधिपतिः यमः पितॄणाम् अधिपतिः इति श्रुतौ ब्रह्म सृष्टिकाले एव उभयोरपि कः कस्य अधिपतिर्भवेत् इति निश्चितवान् तस्मात् यमः पितॄणागं राजा इत्युच्यते पितॄणां राजा यमः स्थानं नीचैः सदपि अस्ति चेदपि दुःखे एव स्यात् इति नास्ति मया दृष्टान्तद्वयम् उच्यते भवद्भिः एतदपि मनसि अवधेयम् If somebody is found in a mental hospital, it is not always negative connotation. He can be a superintendent, he can be a doctor, he can be an advisor kind of. But the place is mental hospital, let us say. Similarly, a prisoner and a warden, jail warden, both will be there in the jail. The location does not alter somebody's ananda or dukkha. So
how are you there, in what connection, that matters. तथैव यद्यपि लोकः नीचैरस्ति, नीचैः स्थितलोकेषु ये तत्र यातनार्थं गच्छन्ति, that is patients, yes, they undergo दुःख, अपि तु तेषां ये निर्वाहकाः भवन्ति, अधिकारिणः भवन्ति, तेषां स्थानम् अवश्यं तदेव भवति, अपि तु तेषां दुःखादिकं न भवति, आनन्दः अस्ति, अपि तु तेषां मनसि चिन्तादिकं जायते, क्रोधादिकं जायते, अनुग्रहः प्रसादोऽपि जायते, अत एव तेषां तत्र स्थानं निर्दिष्टमस्ति। एष्वेव चतुर्दश भुवनेष्वेव सर्वम् अन्तर्भवति। एकस्मिन् लोके बहवः बहुप्रकारकाः देवाः वा एवं रूपेण देवयोनिषु एवं असुरयोनिषु, असुरापि देवयोनिषु एव अन्तर्भवन्ति, अतः तेषां विभिन्नस्थानम् अपि तु चतुर्दश भुवनेष्वेव भवन्ति, इतोपि पृथक् किञ्चित् नास्ति। पितरैव प्रतिनिधयः, पितरः नाम ये मृताः ते न गच्छन्ति, पितृलोकप्राप्तौ तदर्थं किञ्चित् तपादिकं तप्तव्यं भवति, पितृत्व प्राप्त्यर्थमपि। तत्र बहुप्रकारकेण यस्य कस्यचित् अन्त्येष्टिकर्मादिकं न कृतं भवति तस्य शरीररूपेण अनुभवः न भवति, विना शरीरं केचन तिष्ठन्ति इति श्रुतौ उच्यते, तेषां तत्र भूत प्रेत पिशाचादयः इत्युच्यन्ते, येषां मृतिः जाता, संस्कारपूर्वकं देवशरीरं न लब्धम्, उत्तरशरीरं न लब्धं, तादृशानां मध्ये स्थितानां विभिन्नप्रकाराः सन्ति, तेषु श्रुतिः वदति देवा मनुष्याः पितरोऽसुराः, देवा मनुष्याः पितरस्तेऽन्यतः आसन्, असुराः रक्षागुंसि पिशाचाः तेऽन्यतः इति तेषां मध्ये युद्धादिकं प्राचलते इति। आसुरयोनिषु अन्तर्भूताः पिशाचाः भूतानि इत्याद्युच्यते, अपि तेषां पूर्णतया विकासः न सञ्जातः, शरीरादिकं केषाञ्चित् नास्ति, शरीरादिकम् अस्ति चेदपि क्षुत्पिपासा शान्तिर्न भवति इत्यादि बहुप्रकारेण तदर्थमेव पितृकार्यम् अवश्यं कार्यं, तर्हि पूर्णता भविष्यति, अग्रे गमने सौकर्यं भविष्यति इत्यर्थम् एतत् करणीयं। So there are different levels which we cannot physically see them, but based on the Shruti Pramana, these are accepted, that some of those who died, who should have had a proper antyeshti done by the adhikaris, their children, etc., it is not done. Then for some of them it can affect. If somebody is Punyashali, probably it won't affect so much. And if somebody goes to moksha, it doesn't matter at all completely. Yadichaspe shavyam kurvanti yadichana iti shrutir vadati. Shava samskara kriyate va nava iti anadritya sakshat mokshagami upasakah brahma prapnotyeva. अपि तु तेषां दोषः भवति ये पुत्रादयः भवन्ति, यैः कर्मादिकं त्यक्तं तेषां दोषः भवति, ते पुनः नरकगामिनः भवन्ति, अपि तु ये मृताः तेषां तस्मात् कोऽपि प्रभावः परिणामः नास्ति मोक्षगामिनः, अन्येषां तावत् कुत्रचित् उपकारः भवति, ते विभिन्नशरीरं गृह्णन्ति, तत्र एतैः दीयमानं पिण्डोदकादिकं तेषाम् उपकाराय कल्पते, तदर्थं तत् कृतं वा न वा इति ये द्रक्ष्यन्ति, that supervising activity is done by those representatives. They know where the earlier pita has gone, they know where the current son is there, is he performing his duty, if he does it, this will help that person in his elevation spiritually. So these things are maintained, properly looked after by those pitru devatah. पितरः अन्ये पितरो नाम यः कश्चित् पिता आसीत् विभिन्न जन्मसु विभिन्नानां जनानां, अपि तु ते पितरः एव न तिष्ठन्ति. After death, he is no more father for anybody, he is no more son for anybody. But for his role that he played as a father to somebody when he was alive, towards that, the person who received those help from him, who was assisted, helped, protected, etc., he has a duty, whether this person is performing his duty or not. Similarly, if he is doing this, the person who helped him in this janma should also get benefited. This correlation is maintained. That is the reason there are devatas. They are given jnana and shakti. They are given the knowledge and the ability to look after this and then carry this cycle further. Avichinna santati bhavishyati loke dharmah sthasyati. एतत्समेव गीतायां तद्दिने उक्तं मया. प्रथमाध्याये अर्जुनस्य विषादः एतदर्थं जातः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः इत्यारभ्य पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः इति. तत्र पितरः पतन्ति नाम यः पिता आसीत् सः आत्मा उत्तमां गतिं प्राप्तुम् अशक्नुवन् सः दुःखम् अनुभवति. एतत् केन ज्ञायते? पितृदेवताभिर्ज्ञायते. तदनुसारं ते तत्सन्ततौ ये भवन्ति तेषाम् अनुग्रहं वा निग्रहं वा कुर्वन्ति. एतदर्थमेव श्रुतिषु देवकार्यरूपेण पितृकार्यरूपेण च भगवान् अर्चनीयः.
न साक्षादिति साक्षात् यदा क्रियते तत्तु मोक्षार्थम् उपासनायां भवति उपासनकाले साक्षात् ब्रह्मैव उपास्यते तद्विहाय अत्र लोके यावत् पर्यन्तं बद्धः भवति संसारी भवति तस्य दायित्वं कर्तव्यम् अस्ति तत्र एभिः अनेन उपकारः स्वीकृतः तत् प्रत्युपकारार्थम् अनृणत्वार्थम् एतद् अवश्यम् अनुष्ठेयम् इति शास्त्रं वदति पिशाचाः भूतानि इत्यादि because ghost kind of thing people translate the translation may not be correct श्रुतौ एवम् अस्ति असुराः रक्षांसि पिशाचाः इत्यादि ते देवताभिः साकं युद्धं कृतवन्तः इत्यादि तत्र दृश्यते वेदेषु भवतु यत् सर्वं ज्ञातव्यम् अस्ति किं किं भविष्यति मरणानन्तरम् इति he has no there is no power given there is no option given to a person to choose something out of his own will. Shastra is the ultimate. We do not know Shastra and we cannot override Shastra. And this is not negotiable. Organ donation also is not all right as per Shastras. In today's situation, political correctness is another. Maybe while alive, yes, some of them, there are some examples in the Puranas that we find. Shiva Chakravarti gave his own mamsa kind of thing. Alarka, the Rishi, gave his eyes to somebody kind of thing. This is one. But these are again exceptional cases. There are complications and Shruti discourages this for the simple reason the karma will also get transferred along with the angas. Then this may be favorable or hostile, we do not know. What do you get, including even blood transfusion? These are today's ways of finding out things, but this is generally detrimental. Destructive. Whatever today we find, and people try to somehow justify, etc. We are not given the power to extend or curtail our own lives except through Vedokta Karmanushtana. Some of the Karmanushthanas can make us Dirghayus, some of them can make Alpayus, etc. But you still have to stick to Vedas if you are an Astika. For Nastikas, we don't have any discussion. We don't really want to even engage with them. Yes, they have their way, we have our way. Good enough. We agree to disagree. That is the way as far as Nastikas are concerned. As far as Astikas go, yes, we are bound by the teachings of Vedas. तर्हि तत्र पुन्नाम नरकविषये एवं गरुडपुराणे उच्यते शृणुतार्थ तत्र गरुडं प्रति विष्णुः वदति तत् गरुडपुराणम् अस्ति तत्र शृणुतार्क्षे यथा न्यायं धर्माधर्मस्य लक्षणं सुकृतं दुष्कृतं नृणाम् अग्रे धावति धावताम् यत्र कुत्रापि नरः गच्छति तेनैव साकं तेन यत् सम्यक् कृतं तत् सुकृतम् इत्युच्यते पुण्यम् इत्यपि अस्य पर्यायः दुष्कृतं पापम् इति पर्यायः तेन यद्यत् कृतं तत् धर्म अधर्मत्वेन परिणमति एतत् साक्षात् न वक्तुं शक्यते यद्यत् निषिद्धं तस्य कथञ्चित् प्रभावः अवश्यं भवति कथं भवति इति न जानीमः अपि तु शक्यते भवितुं यतः यद्यत् निषिद्धं तस्य अस्माकं प्रतिकूलं फलं तस्मात् लभ्यते यद्यत् विहितं तत् क्रियते तस्मात् अनुकूलं फलं लभ्यते आनुकूल्य प्रातिकूल्य मात्रं श्रुतिषु उच्यते भवता आनुकूल्याय प्रयतनीयं प्रातिकूल्यस्य वर्जनम् अपेक्षितम् एतदुभयम् आनुकूल्यस्य सङ्कल्पः प्रातिकूल्यस्य वर्जनम् इति स्पष्टं तत् पाञ्चरात्रादिषु उच्यते गीतायामपि भगवता एवम् उक्तमस्ति केचन धर्मिष्ठाः केचन अधर्मिष्ठाः केचन मध्ये तिष्ठन्ति ये मध्ये सन्ति तेषाम् उपदेशेन यदि शक्यते तान् अनुकूलिनः धर्मिष्ठान् कर्तुं प्रयत्नः विधेयः ये अवश्यं तत्र हठवादिनः भवन्ति तेषां विषये अनादर एव कार्यः इति शास्त्रेषु त्रेधा जनानां विभागः क्रियते तेषु मध्ये अनुकूलाः अस्माभिः उपसर्तव्याः तदेव सत्सङ्गः इत्यादि उच्यते एवम् असतां सङ्गः निवार्यः तच्च नास्तिकादीनां वेदविद्रोहिणां तत्तु तेषां विषये अस्माकं किमपि सम्बन्धः एव नास्ति ये उभयत्र न सन्ति अनुभयाः इत्युच्यन्ते तैः साकं वार्तां कृत्वा द्रष्टुं शक्यते ते यदि श्रद्धादिकम् उपदेशादिना लभन्ते चेत् तर्हि ते अनुकूलाः भवन्तु इति न शक्यते इति यदा ज्ञायते तर्हि त्यक्तव्यम् इत्यर्थः कर्मानुगुणं कदाचित् तेपि अनुकूलाः भविष्यन्ति अपि तु बहुकालानन्तरं भवन्ति इति अस्ति दट् इस् शास्त्रादेव ज्ञातव्यम् अथ यदि ते धर्मविचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ताः अलूक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः इत्येव यदा कदापि यस्य कस्यापि
तत्त्वविषये अनुष्ठानविषये सन्देहः भवति तर्हि वेदविदां धर्मज्ञानां सकाशे गत्वा ते यथा उपदिशन्ति तथा कर्तव्यम् इति श्रुतिर्वदति. टु नो अबौट् विहिता निषिद्धा वेद इस् दि ओन्ली सोर्स्. तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यं व्यवस्थितौ इति गीतायां स्पष्टं भगवता उक्तं. यत् कार्यं यत् अकार्यम् इति व्यवस्थायां शास्त्रमेव प्रमाणं भवति. वेदात् शास्त्रं परं नास्ति इत्युक्तमस्ति. अतः वेदेभ्यः इतिहासपुराणेभ्यः स्वयं ज्ञातुं तथा सौकर्यं सर्वेषां नास्ति. अतः ये ज्ञानिनः सन्ति ये अनुष्ठातारः सन्ति तेभ्यः सकाशात् ज्ञातव्यं. तदपि गीतायाम् उक्तमस्ति. नाम एतत् ममापि तथैव अभिप्रायः अस्ति. शास्त्रे एवमेव दृश्यते. किन्तु एतद् अन्यत् स्वेच्छया यद्यत् कैश्चित् क्रियते, we don't have to ratify individuals personal decisions. एवमस्ति. अतः गरुडपुराणे एवं दृश्यते. कृते तपः प्रशंसन्ति, त्रेतायां ज्ञानसाधनं, द्वापरे यज्ञदाने च दानमेकं कलौयुगे इत्यादि विभिन्नयुगेषु केन केन सिद्धिः लभ्यते इति धर्माधर्मविषये तत्र एवम् उच्यते. गृहस्थानां स्मृतः धर्मः उत्तमानां विचक्षणैः इष्टापूर्ते स्वशक्त्या हि कुर्वतां नास्ति पातकम्. यथाशक्ति दानादिकं कुर्वताम्. इष्टं पूर्तं नाम पूर्तम् इति पूर्वमुक्तं. यदा तटाकादिनिर्माणं, वृक्षारोपणं, जनानाम् अन्नदानादिकम् एतत् सर्वं पूर्तमध्ये भवति. दानं नाम वस्तुदानं, हिरण्यदानं, भूमिदानं, विद्यादानं, कन्यादानम् इत्यादि विभिन्नप्रकारकदानानि सन्ति. इष्टं पूर्तं च स्वशक्त्या ये कुर्वन्ति तेषां पातकं न भवति. तादृशानां गृहस्थानां वृक्षस्तु रोपितः येन खनिकूपजलाशयाः यममार्गे सुखं तस्य व्रजतः नितरां भवेत्. सर्वेपि यमं गत्वा अनन्तरमेव यत्र कुत्र गन्तव्यं तेनैव विभज्य प्रेष्यन्ते. यमं प्रति ये गच्छन्ति तत्र एतत् सर्वं तैः कृतं कार्यं तेषाम् उपकाराय कल्पते. अग्नितापप्रदातारः प्रदातारो यैः शीतपीडिते द्विजे तप्यमानाः सुखं यान्ति सर्वकामैः प्रपूरिताः. सुवर्णमणिमुक्तानि वस्त्राणि आभरणानि च तेन सर्वमिदं दत्तं येन दत्ता वसुन्धरा. भूमिदानस्य किञ्चित् फलम् एवं रूपेण उक्त्वा यानि यानि च भूतानि दत्तानि भुवि मानवैः यमलोकपथे तानि तिष्ठन्त्येषां समीपतः. एवं रूपेण भोजनादिकम् अन्नदानादिकं कृतं. व्यञ्जनानि विचित्राणि भक्ष्यभोज्यानि यानि च ददाति विधिना पुत्रः प्रेते तदुपतिष्ठति. आत्मा वै पुत्रनामास्ति. तत्र श्रुतिर्वक्ति आत्मा वै पुत्रनामासि सजीव शरदशतम् इति जातकर्मसंस्कारे अङ्गादङ्गात् सम्भवसि हृदयादधिजायसे आत्मा वै पुत्रनामासि इति श्रुतिर्वदति. अतः पुत्रस्य एवं दायित्वमस्ति. पुत्रः त्राता भवति यमालये. तथैव पुन्नाम्नो नरकात् अस्मात् तारणं भवति इत्युच्यते. तारयेत् पितरं घोरात् तेन पुत्रः प्रवक्ष्यते. पुत् इत्यस्मात् त्राणं यस्मात् क्रियते सः पुत्रः इत्युच्यते इत्यर्थः. अग्नितापप्रदातारे மூலமே இருக்கா இல்ல நம்ம டெக்ஸ்ட் சரியா இல்ல சைட்ல பாக்க. अतो देयश्च पुत्रेण श्राद्ध श्राद्धवाजी आजीवितावधि यावत् जीवति जीवितान्त आजीवितावधि श्राद्धादिकं करणीयम् इत्यर्थः. अतिवाहस्तदा प्रेतः भोगान् वै लभते सः. यः पिता माता वा मृताः भवन्ति तेषाम् एतत् उपकाराय कल्पते. अतः पुन्नाम नरकप्राप्तिर्न भवति. पुत्रः तस्मात् त्राति इति पुत्रत्वं तस्य भवति इत्युच्यते. एवं बहुत्र मनुस्मृतावपि दृश्यते. पुन्नाम्नो नरकाद् यस्मात् पितरं त्रायते सुतः तस्मात् पुत्र इति प्रोक्तः स्वयमेव स्वयंभुव. एतत् भिन्नप्रकारेण तत् दृश्यते. रामायणेपि एतदुच्यते. पुन्नाम्नो नरकाद् यस्मात् पितरं त्रायते सुतः तस्मात् पुत्र इति प्रोक्तः. पितॄन् यत् पाति वा सुतः. पा रक्षणे इति धातोः पुत्रशब्दः पितॄणां रक्षकस्यापि द्योतकः भवति. एतत् जाबालि रामसंवादे चित्रकूटे एतत् दृश्यते अयोध्याकाण्डे. एवं महाभारते उच्यते पुन्नाम्नो नरकात् पुत्रः त्राति इति पितरं मुने तस्मात् अपत्यसन्ताने यतस्व द्विजसत्त्वम्. गृहस्थैः सर्वैः अपत्यार्थं प्रयत्नः विधेयः. सत्सन्तानेन पितॄणां पिण्डोदक क्रियाः यथा क्रियन्ते तथा प्रयत्नः विधेयः. पुन्नाम्नो नरकात् यस्मात् त्रायते इति महाभारते अन्यत्रापि दृश्यते. एतदुभयं महाभारतस्थं. श्रुतावपि कूष्माण्डमन्त्राः इति सन्ति.
अस्माभिः प्रतिदिनं क्रियमाणकार्येषु मध्ये यद्यत् पापरूपत्वेन सम्भवितुं शक्यं तेषां निवारणार्थं केचन मन्त्राः उपदिष्टाः तेषां होमादिकमपि बहुपापसञ्चये करणीयम् इत्युच्यते तेष्वपि एतद् दृश्यते वेदभाष्ये अपि एवं दृश्यते सर्वं कार्यं पुत्रादीनामेव गतस्य तस्मात् यदि सः अन्यस्मिन् लोके भवति प्रतिदिनं क्रियमाणकार्येण किञ्चित् किञ्चित् फलं भवति तस्य तस्य अधिका क्षुत् भवति अधिका पिपासा भवति अपि च तस्य अन्न जलादि दातारः न सन्ति तत् खादनार्थं शरीरमपि न भवति अतः तत् शरीरप्राप्ते एतत् सर्वं करणीयं तत् गरुडपुराणे उक्तमस्ति प्रथमदिनकार्येण दहनकार्येण किं भवति गतस्य प्रेतस्य आत्मनः एवमेव द्वितीयदिने अस्य सञ्चयनेन किं भवति तदनन्तरं नित्यविधिः इति भवति वासोदकपिण्डोदकदानादिकं कार्यम् इत्युक्तं तस्मात् किं किं लाभः इत्युच्यते तत्र गतस्य मृतस्य शरीरप्राप्तौ एते उपकुर्वन्ति अग्रिमशरीरप्राप्तौ इत्येकं तच्च पञ्चाग्निविद्या यथा अस्माभिः दृश्यते स्वकर्मणा यद्यत् लभ्यते तत् तत्र उक्तं तत्र उपकारकं यद्यत् कर्तुं शक्यं पुत्रादिभिः तदत्र अन्त्येष्टिविषये उच्यते प्रतिदिनस्य कार्यस्यापि फलं तत्र यत्र मया पूर्वं प्रदर्शितं गरुडपुराणे प्रेतकाण्डः इत्यस्ति तत्र प्रेतशब्दस्य अर्थः शरीरात् बहिर्गतः इति प्र उपसर्गः इतः इण् गतौ इति धातोः शरीरात् बहिर्गतः तस्य तावत् अन्तस्थ अवान्तरस्थितिर्भविष्यति कञ्चित् कालं यावत् यदि कश्चित् सम्यक् एतत् कार्यं सपिण्डीकरणम् इति किञ्चित् कार्यमस्ति 12 दिने कर्तव्यं तदनन्तरं तस्य पितृभिः संयोगः भवति इति तत्र पूर्वजैः पितृभिः संयोजनं यदा क्रियते पिण्डसंयोजनम् इत्युच्यते तदेव सपिण्डीकरणम् इत्यस्ति டெக்ஸ்ட் சரியா இருக்கலாம் பார்ப்போம் பதச்சேதமோ அல்லது அன்வயத்தவங்க தோஷம் இருக்கு பார்த்து சரி பண்ணிக்கலாம் அந்த ஸ்லோகத்தில் ஓகே அதான் பொதுவாக சொல்ல வேண்டிய ஏவம் அஸ்தி தत्र पुन्नाम नरकः इति तैः निर्दिष्टः आसीत् सिलेबस् मध्ये तद्विषये किञ्चित् कल्पनम् अपेक्षितं तदर्थं प्रमाणानुगुणम् अत्र उच्यते अतः एवं रूपेण पुन्नाम्नो नरकात् त्राति इति पुत्रः दुःखात् पुन्नाम्नः त्राता इति पितरः माता पितरौ अस्मिन् जन्मनि यदा शिशुः जायते सः मातरं पितरञ्च पेषयति पीडयति तत्र पद्भ्याम् आहन्ति हस्ताभ्याम् आहन्ति एवं रूपेण तेषां वेदना जायते पुत्रात् तथापि ते सर्वं क्षमन्ते एतत् कारणम् अस्माकम् अस्य पुत्रस्य जन्मना एव अस्माकं पुन्नाम्नः नरकात् भयं नास्ति अतः अनेन अस्माकं प्रति अस्मभ्यम् उपकृतम् अतः एतद् वयं क्षमामहे इति मातापितरौ चिन्तयतः इति श्रुतिर्वदति यदा पिपेष मातरं पितरं पुत्रः प्रमुदितो धयन् अहिंसतो पितरो मया तदग्ने ऋणो भवामि इति मन्त्रः विद्यते कूष्माण्डमन्त्रेषु एते सर्वेषां सम्भावितानि पापानि भवन्ति तेभ्यः मुक्त्यर्थं मन्त्राणां पारायणादिकं वा होमादिकं वा कार्यम् एवं रूपेण तत्र पुन्नाम्नः नरकात् त्राणं पुत्रस्य क्रिया इति वेदेषु अपि उक्तमस्ति अतः तादृशः कश्चन लोकः विद्यते यत्र यातना अनुभूयते यदि कश्चित् अपुत्रत्वेन मृतः भवति नो चेत् पुत्रो नास्ति चेदपि तत्स्थाने अन्यः कश्चित् तस्य अन्त्येष्टिं कर्तुं शक्नोति कर्तॄणां विधाने तत्र 40 प्रकारकाः अधिकारिणः उक्ताः कर्तॄणां पट्टिका एव धर्मशास्त्रेषु उच्यते पुत्रः नास्ति चेत् भ्रात्रादिभिः कर्तुं शक्यते दौहित्रः अस्ति चेत् सः कर्तुं शक्नोति एवं रूपेण विभिन्नानां तत्र सजातीनां ज्ञातीनां मध्ये कश्चित् कर्तुं केनचित् यदि अन्त्येष्टिः क्रियते तर्हि तस्य तस्मात् उत्तरगतौ सौकर्यं भवति इत्यर्थः अस्यापि कर्तुः बहु श्रेयः भवति तस्मात् इति उभयोर्लाभाय तदुक्तमस्ति पश्चिदक्षण्वानविचेतुन्धः अत्रापि कुत्रचित् एवम् उच्यते पुत्रो नाम पुन्नरकात् तत्र भवति जनयितरपि पिता भवति लिङ्गिर्किल पश्यदक्षण्वा तां त्रयस्य पुंसाहुः किञ्च इदमपि श्रूयतां दक्षण्वान् अन्ध एव सन् अन्धः भवेत् बधिरादि भवेत् इत्यादि उच्यते श्रुतिषु पश्यन्नप्यनन्धः न विजानाति एवं रूपेण दोषादि अपाकरणार्थं वेदोक्तं कार्यम् आस्थेयम् अनुष्ठेयम् इत्यर्थः
पित्रापि पूज्यः वन्दनीयश्च तत्र पिता भवति पूज्यः भवति पितृविषये दोषाः कृताश्चेदपि अनेन तस्य प्रतीकारः भवति दोषाणां परिहारः भवति मरणानन्तरम् अन्त्येष्ट्यादि अनुष्ठानेन सत्पुत्रेणैव जातेन वेनोऽपि त्रिदिवं ययौ वेनो नाम राजा अस्ति पुन्नाम्नो नरकात् त्रातः सुतेन सुमहात्मना पृथुः इत्यासीत् तस्य पुत्रः पृथु नाम्नैव पृथिवी इति नाम सञ्जातम् इत्यादि पुराणेषु दृश्यते बहुभिः एतदुक्तं सत्पुत्रेणैव जातेन पुन्नाम्नो नरकात् त्राताः पितरः इति एवं तनयशब्दस्य वेदान्तदेशिकैः एवं बहवः अंशाः उच्यन्ते पितृभिः कथं पुत्रैः साकं व्यवहारो भवति सन्दर्शनादिभिः आह्लादहेतवः पुत्राः तर्हि पितॄणां जीवितकाले सन्तोषं जनयन्ति असमर्थावस्थायां संरक्षकाः भवन्ति वार्धक्यादिषु पुत्रा रक्षन्ति वार्धक्ये इति पितॄणां रक्षा तैः लभ्यते एतदुभयं जीवितकाले भवति पुन्नाम्नो नरकात् त्रातारः येषां जन्मत एव तेषां पुन्नाम नरक न लभ्यते इति तस्मादपि त्राणं सञ्जातम् अपि स्यात् स कुले अस्माकं सर्वभावेन यो हरिं प्रयायाचरणं विष्णुं देवेशं मधुसूदनम् इति महाभारते दृश्यते पितरः वाञ्छन्ते ते प्रतीक्षन्ते अस्माकं कुले तादृशः विष्णुभक्तः भवतु सर्वभावेन यः हरिं प्रयायात् शरणं विष्णुं देवेशं मधुसूदनम् एवं पितरः पितामहः प्रपितामहाश्च सन्तोषेण आह्लादं प्रदर्शयन्ति आस्फोटयन्ति पितरः प्रनृत्यन्ति पितामहाः वैष्णवो नः कुले जातः स नः सन्तारयिष्यति इति वराहपुराणे दृश्यते एवं रूपेण स्वगुणेन पितृपङ्क्तेरपि निस्तारकाः पुत्राः इति आचार्यैः तत्र उक्तः पितृपङ्क्तिर्नाम पितृपितामह प्रपितामहः तेषां सर्वेषामपि तारणं भवति समीचीनेन पुत्रेण शास्त्रोक्तकर्मादि अनुष्ठानं कुर्वता एकस्मिन्नेव अस्मिन् बहुभिः साध्य उपकारः उच्यते इति पुत्रशब्दे बहुवचनमपि प्रयुज्यते तत्र पुत्राः पुत्रैः इति अतः एवं पुन्नामनरकविषये किञ्चित् ज्ञातव्यमस्ति अनन्तरं स्वर्गनरकविषये सामान्येनापि तैरुक्तं सिलबस् लिस्ट् मध्ये तदपि किञ्चित् उच्यते मया स्वर्गो नामकः नरकः नामकः इत्यादि किञ्चित् ज्ञातव्यं मीमांसायाम् एवं निर्णीतं यत् न दुःखेन संभिन्नं न च ग्रस्तमनन्तरम् अभिलाषोपनीतञ्च तत् सुखं स्वपदास्पदम् मीमांसकाः स्वर्ग इति लोकान्तरम् अस्ति कुत्र अस्ति इति विषये अधिकं न विचारितवन्तः स्वर्गे कीदृशः अनुभवः भवति तद् भोगविषये एव तेषां नैर्भर्यमस्ति एतद् एकरूपं सुखं स्वर्गः इत्युच्यते स्वपदस्य अर्थः स्वपदास्पदं किञ्चित् सुखं तस्य सुखस्य विवरणं क्रियते मीमांसायां दुःखेन न मिश्रितं यत् न दुःखेन संभिन्नं यत् सुखं न दुःखेन संभिन्नं that which is not mixed with dukkha tadrisha dukkam na cha grastam anantaram after attaining sarga also one will not be having dukkha nay vishnu bhaktaihi pitarah taryante विष्णु रूपा एव भवन्ति पितरः अग्रे वक्ष्यामि अतः पितरः तृप्ताः भवन्ति तत्र श्राद्धस्यापि यद्यत् श्राद्धं क्रियते श्राद्धसंरक्षकः महाविष्णुः इत्यस्ति तत्र त्रयाणां वर्णनं करणीयम् अग्रे वक्ष्यामि श्राद्धं कथम् आचरणीयम् इति विषये यथा यज्ञो वै विष्णुः इत्युच्यते देवानां विषये एवं श्राद्धसंरक्षकः विष्णुः इत्येव उच्यते गयायामेव श्राद्धं कृतत्वेन ध्यातव्यम् इत्यस्ति गयास्थः गदाधर एव श्राद्धं सम्पूर्णं करोति इत्युच्यते अतः यः कश्चित् विष्णुभक्तः भवति चेत् पितरः तृप्यन्ति पितॄणाम् अत्यन्तं तृप्तिः भवति वैष्णवेन स्ववंशजेन इत्यर्थः अत एव तत्र पितरः आस्फोटयन्ति पुनरुत्यन्ति नः अस्माकं कुले वैष्णवः जातोऽस्ति इत्यर्थः विष्णुभक्तः कश्चित् प्रजायते यथा हिरण्यकशिपुः महा असुरः सन्नपि महाभागवतेन प्रह्लादेन पुत्रेणैव तारितः इत्यन्ते उच्यते एवं रूपेण पितॄणां वैष्णव जन्मना वैष्णव वंशज जन्मना तृप्तिः अत्यधिका भवति इति तस्मात् वराहपुराणश्लोकात् महाभारतात् ज्ञायते श्राद्धस्य सम्पूर्तिः यज्ञस्य सम्पूर्तिः यथा विष्णोः आहुत्या भवति विष्णवे स्वाहा इत्येव पूर्णाहुतिः सर्वत्र उच्यते यज्ञेषु यज्ञो वै विष्णुः इति एवं रूपेण पितृकार्येष्वपि सर्वत्र श्राद्धसंरक्षकः महाविष्णुः इत्येव उच्यते तदर्थं कश्चन ब्राह्मणः निमन्त्रणीयः भोजनीयः इत्यादि विद्यते अग्रे पश्यामः अतः एवं सम्बन्धः शास्त्रेषु
दृश्यते अस्माकम्। एवं मीमांसायां कस्यचित् विशिष्टस्य सुखस्य स्वर्गशब्दवाच्यत्वम् उक्तमस्ति। तस्मिन् सुखे दुःखं न मिश्रितं भवति, यत् न दुःखेन संभिन्नं न च ग्रस्तम् अनन्तरम्। उत्तरत्रापि दुःखेन न योज्यते। अभिलाषोपनीतं च इच्छया यत् किञ्चित् यज्ञादिकम् आचर्य यद् लब्धं यत् साधितं तादृशं सुखं स्वशब्दप्रयोगवाच्यम् इत्यर्थः, स्वर्गशब्दवाच्यम् इति सुखविशेषे स्वर्गशब्दं वदन्ति मीमांसकाः। भवतु नाम, अपि तु तत् कस्मिंश्चित् लोके भवति, केनचित् विशिष्ट दिव्यरूपेण शरीरेण अनुभवादिकम् इति पुराणेषु दृश्यते। तत्र अमरकोशादपि यत् ज्ञातुं शक्यम्। अमरकोशः नाम संस्कृतस्य बहु प्रसिद्धः कोशः अस्ति। तत्र काण्डत्रयमस्ति। प्रथमे काण्डे प्रथमे वर्गे एव स्वर्गवर्गादेव एतत् प्रारभ्यते। स्वरव्ययं स्वर्गनागत्यति तदशालयाः इत्यादि प्रारभ्यते। तत्र उच्यते स्यान्नारकस्तु नरको निरयो दुर्गति स्त्रियां तद्भेदास्तपनावीचि महारौरवरौरवाः इत्यादि नरकाणां वा भवतु स्वर्गस्य वा भवतु विवरणं तत्र दृश्यते अमरकोशादपि। अतः स्वर्ग नाम स्थानं, लोकः कश्चिदस्ति कुत्र सुखानुभवः भवति। वेदोक्त यज्ञादि इष्टदान पूर्तादि कर्मभ्यः यद्यत् फलं लभ्यं तादृशं सुखं तत्र अनुभूयते इत्यर्थः। एवमेव वेदगर्हित निषिद्धकर्मणां ये अनुष्ठानं कुर्वन्ति तेषां दुःखप्राप्तिः नरकादिलोकेषु भवति। तेषां च बहुप्रकारेण भेदाः सन्ति इत्युच्यते। तत्र सङ्घातः कालसूत्रं च इत्याद्याः सत्त्वास्तु नारकाः। प्रेता वैतरणी सिन्धुः स्यादलक्ष्मीस्तु निर्वृतिः। विष्टिराजोः कारणात् यातना तीव्रवेदना पीडा बाधा व्यथा दुःखम् आमनस्यं प्रसूतिजं। तत्र पुनर्जन्मनि अस्माभिर्दृष्टं पञ्चाग्निविद्याया मातुर्गर्भात् बहिर्निस्सरणमपि बहु क्लिष्टमस्ति इति। तस्य आमनस्यम् इति शब्दः तद् दुःखस्य कृते प्रयुज्यते। प्रसूतिजं, प्रसवकाले यज्जायते दुःखं तस्य आमनस्यम् इति वक्तव्यं। पीडा बाधा व्यथा यातना वेदना इत्यादि नरके यादृश अनुभवः भवति तद्विषये कोशेऽपि एवम् उक्तम्। एवं तत्र सिलेबस् मध्ये एतदस्ति। वेरियस् देवगणास् such as यक्षा गन्धर्वान् and devalokas, this is mentioned. Of course this is not exhaustive, I just tried to write. There also अमरकोशात् एतत् ज्ञायते। आदित्य विश्व वसवः तुषिताः भास्वराः अनिलाः महाराजिका साध्याः रुद्राः इत्यादयः गणदेवताः भवन्ति। अमरादपि ज्ञायते। विद्याधराप्सरो यक्ष रक्षो गन्धर्वकिन्नराः पिशाचो गुह्यकसिद्धो भूतोमी देवयोनयः। एते सर्वे देवयोनयः भवन्ति। देवताः नाम एकरूपाः न भवन्ति। यथा मनुष्येषु ब्राह्मणक्षत्रियवैश्यशूद्र अनन्तरं पञ्चमः चण्डालः इत्युच्यते, तद्वत् देवतास्वपि प्रभेदाः भवन्ति, अवान्तरविभागाः भवन्ति। तेषामेव आदित्याः रुद्राः वसवः इत्येकतः विभागः। एवं रूपेण विद्याधराः अप्सरसः यक्षाः रक्षांसि गन्धर्वाः किन्नराः पिशाचाः गुह्यकाः सिद्धाः इत्यादयः एवं साध्यादेवताः एवं गणदेवताः भवन्ति। देवयोनयः विभिन्नाः सन्ति। तेषां लोकः भूलोकात् उपरि अस्ति, तावत् ज्ञातव्यम्। एवं रूपेण श्रुतिष्वपि बहु तत्र उक्तं विद्यते। गन्धर्वाणां विषये एवम् उच्यते। आरण्यके, तैत्तिरीय आरण्यके आरुणकाठकचयनम् इत्यस्ति। महाग्निचयनम् इति यद् गृहस्थेन क्रियते तत् सदृशं किञ्चित्, अपि तु विना अग्ने किञ्चित् कार्यं वानप्रस्थैः इति। तत्र तादृशचयने जलमेव प्रयुज्यते, अग्नेस्थाने इत्यादि प्रयुज्यते। तत्र बहु अरुणप्रश्नः इत्यस्ति। सूर्यनमस्कारार्थं प्रयुज्यते इति जनैः प्रसिद्धमस्ति, जनानां मध्ये प्रसिद्धमस्ति। तत्र एवम् उच्यते। अथ गन्धर्वगणाः स्वानभ्राट् अङ्गारिर्बम्भारिः हस्तस्सु हस्तः किशानुर्विश्वावसुः मूर्धन्वान् सूर्यवर्चाः कृतिरित्येकादश गन्धर्वगणाः इत्यादि श्रुतिर्वदति। गन्धर्वाणां गणाः भवन्ति, तेषु एकादश प्रभेदाः, एते तेषां नामानि। सोमयागेपि येषां तत्र प्रयोगः दृश्यते। अतः तत्र देवयोनिषु बहुधा अन्तर्विभागादिकम् अस्ति। अनन्तरम् एते लिखितम् आदित्य वसुरुद्रादिलोकाः इति तत्र पाठ्यक्रमे अस्ति। वसुरुद्रादित्यरूपेण सामान्येन प्रयोगः भवति। महाभारते एवं दृश्यते येषां विषये। अष्टौ वसवः, रुद्राः एकादश, आदित्याः द्वादश इति श्रुतिषु दृश्यते। चारणाः, they are something like informants, where whatever is happening, they are observers for all the events in the universe. Then they just try to report to various people who care.
some of them to their own bosses like Indradaya. That is, people have direct knowledge plus through certain sources. So these are people like maybe equivalent to correspondents or press people kind of thing. See, sarvatra yatra kutrapi kinchite samichanam asamichanam va jagati pravartate तत्र ते गत्वा तत् पश्यन्ति साक्षिणः भवन्ति तैः यत् उक्तं तत् स्वीक्रियते इत्यर्थः सिद्धाः चारणाः इत्यादयः यद्यत् चरणं यद्यत् घटनादिकं लोके सञ्जायते तेषां विषये येषां ज्ञानमस्ति ते साक्षात्कृत्य ते वक्ष्यन्ति अन्यदेवान् प्रति वा भगवते वा सामान्येन स्पैस् इत्यादयः ये भवन्ति एस्पेनेज् इत्यादि ये कुर्वन्ति तेषामपि चारणशब्दः प्रयुज्यते रामायणे तथा दृश्यते रावणः रामस्य सैन्यविषये सूक्ष्मतया ज्ञातुं कांश्चित् चारणान् प्रेषयति इति ते दूताः न भवन्ति दूताः भिन्नाः चारणाः अन्यरूपाः ते गुह्यरूपेण गूढरूपेण कार्यं कुर्वन्ति अदृष्टाः भवन्ति इति तेषां विशेषः अस्ति अपि तु तैः सर्वं ज्ञायते साक्षात् दृष्ट्वा उच्यते इत्यर्थः अतः तेषामपि देवयोनिषु अन्तर्भावः उक्तो विद्यते अतः अस्माकं कर्मणां यद्यदस्माभिराचर्यते यद्यपि एकाकी सन्नपि किञ्चित् क्रियते केनचित् संसारिणा सः चतुर्दशभिः साक्षिभिः सर्वदा दृश्यमान एव अस्ति इति शास्त्रं वदति तत्र चारणाः एके नारदोऽपि तत्र अन्तर्भवति अपि तु नारदः देवर्षिरस्ति तेन सम्यक् कर्तुं शक्यते एतैः किञ्चित् व्यत्यस्तुं न शक्यते केवलं ते द्रष्टारः भवन्ति उपद्रष्टारः भवन्ति नारदादीनां सप्तर्षीणां कृते ते जानन्ति तत्र अन्यथापि कर्तुं शक्नुवन्ति अनुग्रहं वा शापं वा दातुं शक्नुवन्ति चारणाः तथा न भवन्ति अतः तत्र वसुरुद्रादित्यविषये नहि तत्र यदा समुद्रलङ्घनं क्रियते हनुमता तत्समयेपि सिद्धाः चारणाश्च तत्र प्रेक्षकरूपेण आसन् इति तत्र निर्दिष्टमस्ति तैरपि रावणं प्रत्यपि एतद् ज्ञाप्यते तव अन्तकालः सन्निहितः इति तैः एतद् ज्ञाप्यते सूच्यते ईदृशं दुष्करं कर्म केनचित् क्रियते चेत् तच्च रामस्य प्रभावेण भवति चेत् तर्हि भवते विनाशकालः सन्निहितः इति तैः सूच्यते इत्यस्ति चारणाः देवेषु अन्तर्भूताः चारणाः चाराः इत्युच्यते यदि लौकिके मनुष्येषु मध्ये राजानः राजनीतौ चारान् प्रेषयेयुः इति चारेण परसैन्यादिसङ्कलनम् आकलनम् इत्यादि क्रियते राजनीतौ विद्यते तत्स्थानं देवानां कृते ये कुर्वन्ति ते चारणाः इत्युच्यन्ते गन्धर्वाणां ततो लोकः परतः शतयोजना देवानां गायनाः ते च चारणाः स्तुतिपाठकाः तत्र तैः सामान्यरूपेण भगवतः माहात्म्यत्वेन लोके यद्यत् प्रचरति तद्दृष्ट्वा तद्विषये भगवतः गुणादिकं स्तूयते इति तेषां चारणानां विशेषे भागवतेपि तथा दृश्यते गन्धर्वविद्याधरचारणाप्सरः स्वरस्मृतिः असुरानीकवीर्यः इति एवम् अन्तर्बहिश्च भूतानां पश्यन् कर्माणि चारणे उदासीनैवाध्यक्ष वायुरात्मैव देहिनां भगवतः एते सर्वे नियुक्ताः अधिकारिपुरुषाः लोकस्य व्यवहारे संरक्षणार्थं तथा ईदृशप्रकाराः देवयोनिषु अन्तर्भवन्ति वसूनां मध्ये 8 वसवः इति 11 रुद्राः इति 12 आदित्याः इति च श्रुतौ सर्वत्र दृश्यते यज्ञादिष्वपि तेषां विभिन्नसवनेषु विभिन्नप्रकारेण योजनं विभिन्नछन्दसां तेषां च सम्बन्धः इत्यादि श्रुतौ उच्यते तिष्ठुप्छन्दः वसूनां साम्यमेति गायत्री छन्दः वसूनां साम्यं तिष्ठुप्छन्दः रुद्राणां साम्यं जगती छन्दः आदित्यानां साम्यमेति इत्याद्युच्यते तत्र अष्टानां वसूनां नामानि महाभारते एवम् उच्यन्ते धरः ध्रुवः सोमः अहः अनिलः अनलः प्रत्यूषः प्रभासः इत्येते 8 वसवः इति अपि तु येभिः लोके यद्यत् प्रतिदिनम् अस्माकम् अपेक्षितं तत्सर्वं कार्यते इत्यपि ज्ञायते कालादि कालभेदस्य कालविशेषस्य ते अभिमानिनोऽपि भवन्ति इति एवम् So one of the Vasus is supposed to be Bhishma, right? Last, Prabhasah. Vasunam Ashtama Vasuh. Prabhasah Bhishma Asi. Prabhasah Bhagavad Amsha. Gitayam Krishnena Uktam. Vasunam Ashtama Vasuh. Ityuktam. Tadatsamaya sa Mahajnani. Ityuchyate. Krishna api bahu prasamsatitam. Yuddhad anantaram api Yudhishtiram prashayati. Bhishmam gatva dharmam janihi. Tasmin astamite Bhishme. Kauravanam kulodvehe. Jnanan yalpi bhavishyanti.
तस्मात् संचोदयाम्यहम् इति कृष्णः वदति युधिष्ठिरं प्रति। यमेव युद्धे योद्धुम् आदिष्टवान् कृष्णः तमेव भीष्मं प्रति गत्वा उपस्थित्य प्रणिपत्य तस्मात् जानीहि तस्य मरणानन्तरं कोऽपि धर्मज्ञः नास्ति इति कृष्णः वदति। ज्ञानान्यल्पी भविष्यन्ति इति वदति। आमां स एव। अत एव तत्र एवं विभागाः शास्त्रेषु उच्यन्ते। एवं मृगव्याधः, शर्वः, निवृत्तिः, अजय एकपात्, अहिर्बुद्धिः, पिनाकी, दहनः, ईश्वरः, कपाली, स्थाणुः, भवः इति 11 नामानि रुद्राणां भवन्ति। एते 11 रुद्राः स्मृताः इत्युच्यते। एवं आदित्यानां 12 आदित्याः सन्ति। धाता, मित्रः, अर्यमा, शक्रः, वरुणः, अंशः, भगः, विवस्वान्, पूषा, सविता, त्वष्टा, विष्णुः इति 12 नामानि भवन्ति। तत्रापि 12 एव विष्णोरंशः। जघन्यजः यः अन्तिमः स सर्वेषाम् आदित्यानां गुणाधिकः भवति। आदित्य विष्णुश्च आदित्यानाम् अहं विष्णुः इति गीतायां भगवान् वदति। आदित्येषु मध्ये विष्णुर्नामकः कश्चिदस्ति, सः भगवतः अंशः इति। आदित्यानाम् अहं विष्णुः इत्युच्यते। एवं 11 तथा त्वष्टा विष्णु 12। 12 आदित्यः पुत्राः शक्रमुख्याः, तेषाम् अवरजः विष्णुः यत्र लोकाः प्रतिष्ठिताः। इन्द्रस्य अनुजत्वेन तेन जातम्, अत एव उपेन्द्रः इत्यपि नाम अस्ति। वामनावतारकाले इन्द्रस्य त्रैलोक्यं पुनर्दापयितुं महाबलिं गत्वा याचित्वा पुनः त्रैलोक्यं दत्तम् इन्द्राय इत्युच्यते। तत्रापि उपेन्द्रः इति विष्णोः नाम अस्ति। उपेन्द्र, इन्द्रः, वरजः इति अमरकोशेऽपि दृश्यते। अतः एवं वसु, रुद्र, आदित्यरूपेण 8, 11, 12 च अनन्तरम् अश्विदेवताः 2 इति मिलित्वा 33 देवताः इत्युच्यते। एण्वर्, पदिनोरुवर्, ईररुवर्, ओरिरुवर् इति आழ்वार् प्रभृतिरपि 33 देवतानां विषये उच्यते। 8 वसवः, 11 रुद्रः, 12 आदित्याः, 2 अश्विनौ मिलित्वा 33। 33 अमरर्के इति आण्डाळ् अपि वदति। एवं विभिन्नस्थानेषु अस्माकम् एवं शास्त्रे उक्तानां वसुरुद्रादित्यादीनां विषये ज्ञानं भवति। श्रुतौ अन्यथा। Guruvarya, what does Gunadikah mean here? Sarvesham Gunadikah nama. Most excellent among by qualities is the excellent. Gunat Anyabhya is excelling all others. He is supreme in terms of his qualities, attributes, excellent. See, just because he is born last does not mean he is inferior. He is just trying to show position does not matter. The ability of attributes matter. That is the kind of subject. सर्वत्र तत्रापि वसूनाम् अष्टमो वसुः इत्युक्ते अष्टमवसुत्वात् दोषो नास्ति। अष्टमवसुरेव उपयुक्तः आसीत्। भीष्मपितामहः इति अस्माकं सहस्रनामादिकं तेनैव उक्तं। युधिष्ठिर तमेव पृष्ट्वा एतदेव सर्वधर्माणां धर्मः अधिकतमो मतः इति सः वदति। सर्वधर्मान् ज्ञात्वा तेषु मध्ये यः अधिकतमः इति जानन् स एव उपदिशति। अतः एवं रूपेण लोकस्य व्यवहारस्थितिः कथं भगवता निर्वाह्यते, निरुह्यते इति विषये एतत् ज्ञातव्यं। तदर्थमेव पितृकार्ये एते उपयुज्यन्ते। वसुरुद्रादित्यरूपाणां पितृपितामहप्रपितामहानाम् इत्येव वक्तव्यम् इत्यस्ति। तदर्थमेव येषां स्थाने देवेषु मध्ये यथा भवन्ति तथा पितरौ अपि भवन्ति। उभयमपि कार्यं, देवपितृकार्यम् उभयमपि न त्यक्तव्यम् इति श्रुतिर्वदति। अत्र श्रुतौ अन्यथापि किञ्चित् दृश्यते। आदित्यवसुरुद्रादिरूपास् इति सिलेबस् मध्ये आसीत्। Some of them, of course, I don't know what made them think of. Agnishcha Jatavedascha, Sahojajira, Prabhu, Vaishwanaro, Naryapascha, Bankiradacha, Suptaha, Visarpeva, Ashtamognina, Ete, Ashtau, Vasavaha, Kshitaha, iti Shrutir Vadati. Teshante, Vivina Rupan Nijante, Yathattu Eva, Prati Rutu, Ete Bhidyante, Agneha, Archer, Varna Vishesha, Jvalaya, Varna Vishesha, Bhavati, Nila Archischa, Pitaka, Archischeti, Ityadi Shrutir Vadati. Ete Vasavaha, एते तावत् आरुणकाठकचयने अग्नेः रूपभेदः अपि तु वसुशब्देन उच्यन्ते। वसु नाम ऐश्वर्यम् इत्यर्थः। अतः वसवो नाम संज्ञा केषाञ्चित् देवानां, वसुर्नाम कार्येणापि किञ्चित् फलप्रदः श्रुतिषु उक्तोऽपि शक्यते। तेऽपि अष्टावेव भवन्ति तेषाम् एतानि नामानि। अतः अथाग्नेरष्टपुरुषस्य वसूनागं रुद्राणां वसूनामादित्यानां रुद्राणां स्थाने इत्यादि श्रुतिर्वदति। अग्नेः अष्टपुरुषस्य इष्टकोपधानैव नियुक्ताः विभिन्नरूपवन्तः अपि वसवः इत्युच्यन्ते। एतदेकरूपम्। एवमेव रुद्राणां विषये वायोः अथ वायोरेकादशपुरुषस्य एकादशस्त्रीकस्य इत्युच्यते। प्रभ्राजमानाः, व्यवदाताः, वासिकवैद्युताः, रजताः, परुषाः, श्यामाः, कपिलाः, अतिलोहिताः, ऊर्ध्वाः, अवपतन्ताः, वैद्युतः इति एते 11 रुद्ररूपाणि। अपि तु एते वायुना अधिष्ठिताः भवन्ति।
वायोः एकादशपुरुषस्य एकादशस्त्रीकस्य इत्यपि उच्यते। अतः वसूनाम् अग्निः, रुद्राणां वायुः अधिपतिः, आदित्यानां सूर्य एव इति कृत्वा द्वादश आदित्यानां विषये अत्र विशेषः नोक्तः। एवं सपत्नीक पितृपितामह प्रपितामहः सपत्नीक वसुरुद्रादित्यरूपाः इति श्राद्धेषु विहितमस्ति। अत एव येषां स्थाने देवयोनिषु ये यत् कार्यं कुर्वन्ति तत्सदृशं पितृषु पितृलोकेषु मध्ये पितृषु एवं प्रतिनिधयः भवन्ति। अतः उभयरूपेणापि अस्माभिः शास्त्रोक्तं कर्म अनुष्ठेयम् इत्यर्थः। तत्र महाभारते एतत् सर्वम् एकस्मिन् सम्पूर्ण अध्याये दृश्यते। गुरुवर्य, पुनरेकवारं भेदः कः? इदानीम् उक्त वसुरुद्र रूपश्च पूर्वमुक्त एकं वैदिकम् आरुणकाठिकचयने प्रयुज्यते, अन्यत् देवानाम् अन्तर्विभागः वसवः रुद्राः आदित्याः इति तत्सदृशं पितृष्वपि भवन्ति। तत्र देवेषु पितृषु च केचन लोकव्यवहारार्थं भगवता अधिकृताः पुरुषाः भवन्ति। श्रुतौ अग्नेः विभिन्नप्रकाराः, वायोः विभिन्नप्रकाराः अपि वसुरुद्ररूपेण उच्यन्ते। सूर्यस्य विभिन्नप्रकाराः अश्वमेधादिषु 12 नामानि उच्यन्ते। तत्र एवमस्ति, याज्ञिकप्रक्रियायां तेषाम् अन्यविनियोगो अस्ति। तत्र इष्टकोपधाने विशिष्य विनियोगः, अपि तु तत् सर्वैः करणीयम् इति नास्ति। तत्र अधिकारः यस्य अस्ति, यत्र शक्यते तत् शक्यम्, अपि तु सर्वैरपि यत् करणीयं तत्तु देवपितृयोनिषु मध्ये ये भवन्ति तत्र प्रतिदिनं देवर्षिपितृतर्पणादिकं यत् क्रियते तत्र एतेषां भागः अस्ति। श्रुतौ किञ्चित् अधिकमपि शक्यते। तत्र किमस्ति, आरण्यकोक्त आधानेन आरण्यकोक्त इष्टिभिः मोक्षार्थं बहु सौकर्यं कल्प्यते। एतत् तावत् लोकव्यवस्थार्थमेव अस्ति। देवपितृमध्ये ये वसन्ति, देवैः पितृभिश्च यः उपकारः क्रियते तत्तु त्रिवर्गार्थं भवति। मोक्षार्थमपि शक्यते वेदोक्तं तावत्, अपि तु तत्र भिन्ना एव देवताः भवन्ति, नामानि तदेव तान्येव भवन्ति इत्यर्थः। तत्र किमस्ति, किञ्चित् बन्धकमपि संसारे सन्नपि किञ्चित् प्रयोजनं तस्मात् भवति। अस्माकम् उपकारप्रत्युपकाररूपेण धर्मानुष्ठानार्थम् उपकुर्वन्ति। अन्यत् तावत् एकैकस्य कृते वैयक्तिक मोक्षप्राप्तौ ये उपकुर्वन्ति। तत्र अग्निद्वारा साध्यम्, अनन्तरं जलद्वारा साध्यं, विना तदपि साध्यं मोक्ष आश्रमे। एवं विभिन्न आश्रमेषु कृते तेषां different connotations, though the same words do mean that there is a kind of gradual elevation, gradual evolution. I don't know this syllabus, they must have meant the normal Vasudraditya, but I also said since it is also a course based on Vedas, not only from Purana, that yes, there is also something which is further elevating you, something which is a bridge between this and getting to moksha. त्रिवर्ग अपवर्गयोः सम्बन्धमपि कश्चित् कल्पयति, तद् श्रुतिः तथा वदति इत्यपि ज्ञातव्यम् इत्यर्थः. So Arunakataka Chayanam is one type of yajna? Yes, yeah, this is, but this does not have the physical agni basically, that is it. There water is used in its place. Even the ishtakas, that is, here we actually put the bricks which are earthen, made out of mud. There it is only water, yes, there is only bhavana rupaha. Tatra jalam bhavayet ishtakattvena ityartha. विभिन्न जलम अस्ति, तत्र शतं प्रकारं जलस्यैव विभागः उच्यते। अभीष्टकः उपदधाति इति, अप एव इष्टकाः भवन्ति इति, आपः इष्टकाः भवन्ति तत्र उच्यते। अरुणप्रश्ने तत्र जानुदग्निमुत्तरवेदीं खात्वा अपां पूरयति इत्युच्यते। जलेन पूरणं करणीयं, यद्यपि उत्तरवेदी अत्रापि भवति, सोमयागे उत्तरवेदी भवति, अपि तत्र अग्निः प्रयुज्यते। तत्स्थाने जलं पूर्यते। तत्र पुष्करपर्णे पुष्करदण्डे पुष्करैश्च सज्ञस्तीर्य इति आकाशे होमः इत्यादि तत्र बहवः विशेषाः उक्ताः सन्ति। That is, after somebody has got detached, after completing his worldly duties, then he returns to the forest. Then he starts thinking about this very same yajna I did for the laukika purpose. Now they have some different origin. They can also lead us to something away from this, away from the bondage. तस्मिन् समये आरण्यकानाम् उपयोगः, आरण्यके यद् उच्यते तत्र तैत्तिरीय आरण्यके एवं दृश्यते। अतएव तत्र this is a gradual process of spiritual elevation. So there what happens, one can just keep on mulling over what he did, what next, kind of, which at what stage is suitable to a person, kind of. The sambandha is still maintained. The very same things that you did, it's not wrong. It is not that you have to undo them. Only that is you have to reorient. You have to also think about in a different form. Think about their origin. Think about their creation. They were useful. They were taken for granted as they are there. How did they come into there in the first place itself is then
through contemplation learned. That is so you will have the same word, same kind of thing, but the different kind of connotation, different kind of result that it will give you. But this will be helpful for individual. Here, this is meant for the entire society. So that is the reason Devapitra Karyabhyam na pramoditavyam, Swadhyaya Pravachanabhyam na pramoditavyam is to maintain the world order in equilibrium, in a state of harmony, in a state of happiness. This is universal. That is individualistic. So this is the kind of difference. You go from the cosmic, the macrocosm to microcosm, and so then they are also. Mahodaya, if one goes to Vasuraditya lokas, right, like father, grandfather, great grandfather, so does that mean that they have to be born again in order to get moksha, or is there a path for this lokas to moksha? तत्र मधुविद्यादिषु तेषाम् अधिकारः अस्ति. देवभूतानां देवस्थानादेव मनुष्यादिकम् अप्राप्यापि ब्रह्म प्राप्तुम् उपासने तेषाम् अधिकारः अस्ति इति मधुविद्याप्रकरणे ब्रह्मसूत्रे यत् निर्णीतमस्ति. मनुष्याणाम् अधिकारः इति पूर्वम् उक्तं सूत्रकारेण. तर्हि मनुष्याणामेव वा अधिकारः तदुपरि स्थितानाम् अस्ति वा न वा इति जैमिनिः पृष्टवान्. तत्समये तेषामपि अस्ति, यदि अर्थित्वमस्ति इति सः वदति. तत्र अंशद्वयम् अपेक्षितम् उपासने, अर्थित्वं सामर्थ्यम् इति. सामर्थ्यम् अवश्यम् अस्ति तेषां. तत्र तिर्यग्योनिनां स्थावरयोनिनां सामर्थ्यं नास्ति, अतः अर्थित्वमपि न भवति. अर्थित्वम् अस्ति चेदपि निष्फलं भवति. मनुष्यस्य उभयं शक्यते. देवतानां सामर्थ्यम् अवश्यम् अस्ति, अर्थित्वम् अस्ति चेत् तर्हि ते अपि अधिकारिणा भवन्ति इति तत्र सूत्रे निर्णीयते. तदुपर्यपि बादरायणः सम्भवात् इति ब्रह्मसूत्रे एतत् निर्णीतं. प्रथमाध्याये तृतीयपादे एतदस्ति. अतः तत्र तस्मात् स्थानात् मोक्षं प्रति गन्तुम् उपासनादिकं ब्रह्मणापि शक्यते कर्तुं. चतुर्मुखेनापि मोक्षार्थम् उपासनं कर्तुं शक्यते. पुनरपि ब्रह्मत्वं प्राप्तुं प्रयत्नः विधातुमपि शक्यते. कः किं करोति इति अस्माभिर्न वक्तुं शक्यं. तत्र पुराणे उक्तमस्ति, ब्रह्मा युगकोटिसहस्राणि विष्णुमाराध्य पद्मभूः पुनः त्रैलोक्यधातृत्वं प्राप्तवान् इति शुश्रुम इति दृश्यते. एकवारं ब्रह्मा आसीत्, ब्रह्माण्ड अधिपतिरासीत्. पुनरपि तदर्थं यावान् सुकृतविशेष अपेक्षिता पुनरपि तेन अनुष्ठितं. पुनः द्वितीयवारमपि सः ब्रह्मपदवीम् आस्थितः इति पुराणेषु दृश्यते. Both are possible, but if someone has the detachment, has the tendency, then they can go, they need not come back to this loka. This is possible. Yeah, Tattu Sutre Nirniyatam Asti. Anantram, this whole chapter I have just kept for reference. All the entire creation, the Shat Prajapataya, Tebhya, Keke Jata, Etan Madhya Tad Antarbhavati, Vasarudhadityana. So it can't be taken out of context. So I just put, there are about 70 slokas in that full Sarga in Mahabharata. There we find. But Ramayana also has the same thing. The whole idea is to see, you can, when you can find time or things like that. There are, see, this is not that out of the hat or something we are saying. That's the whole point. For the sake of authenticity, I have just tried to put, fine, this is found here, these are the words. Then someone can further try. See, any discussion should have basis. That's the whole idea. Similarly, Naraka Vishay, Vishnu Purana is Spashtam Muktam, Sarvesham Namani. Mayatu Tavat Parihasartham Uchyate. You can replace this as any of your places in the US, UK, etc. Tatra evam vidyate. Kim kritena kim bhavati iti tatra uktam. Tatascha narakaha vipra bhuvaha adhaha salilasya cha papinaha yeshu patyante tan shunushru mahamune iti Maitreyam prati Parasharaha vadati. Vishnu Purana yat drishyate dvitiyamshe rauravaha sukaraha rodhaha talaha visasanaha mahajwalaha taptagumbaha lavanaha vilohitaha rudhirambaha vaitaranihi krimishaha कृमि भोजन असिपत्रवनम कृष्ण लाला भक्ष पूयवह वह्निज्वाल संदंश कालसूत्र इत्यादयः स्वभोजन अप्रतिष्ठ इत्यादि इत्येवमादयश्च अन्ये नरकाः भृशदारुणाः यमस्य विषये घोराः शस्त्राग्निभयदायिनः पतन्ति येषु पुरुषाः पापकर्म रतास्तु ये शस्त्रैः अग्निना भयेन एते पीड्यन्ते एवं रूपेण तत्र दुःखानुभवः भवति इत्युच्यते। कूटसाक्षी एवं कस्य कीदृशं नरकं प्राप्यते इति बहु तत्र उक्तम् अस्ति। एतत्तु ज्ञातव्यं कुतः पूर्वजैः किञ्चित् अनुष्ठाने आनीतं। तत्र सम्प्रदायादीनामपि आधारं कुत्रचित् अस्ति। आधारेण साकं विना तत् सर्वज्ञानं केवलम् अनुष्ठानेन तत् फलं लभ्यते। You don't have to know how the food that is eaten is getting digested. You don't have to know the digestive system to eat and quench your hunger.
सिमिलर्लि फलं प्रधानं तत्तु अनुष्ठानेन लभ्यते ज्ञानम् अस्ति चेत् वरं विनापि तत् अनुष्ठानं केवलम् अस्ति चेदपि उपकाराय भवति आमां नीचलोकेषु एतन्तु आमाम् अतलवितलसुतलेषु विभिन्न लोकेषु विभिन्न नरकाः सन्ति इत्युच्यते आमाम् अत एव that is the holistic view has to come. One of the reasons I am trying to put effort is let there be a proper appreciation of where do you find number one information, two how to assimilate that, how to put them together, integrate them. There is a holistic thread that is running through, and that is the Vedas. So that is the reason we are just wanting. One may find them apparently contradictory kind of. That's the reason I am just trying to see there is no contradiction, and one supports the other, one elucidates the other. Tat upabrahmana shabdah prayujyate vedokta vishayasya upabrahmanam visadikaranam spashtikaranam drishtantadiभिः prashnottaradiभिः upakhyanaiः evam. That is, you are given case study, different live situations from which you can benefit, not directly from a mantra. It's not that easy. अतः किं भवति तद्यत् महर्षिभिः कृतम् अस्ति पुराणे निक्षिप्तं तद् अस्माभिः उपयुज्यते इत्यर्थः. अतः असुरापः ब्रह्मः हर्ता सुवर्णस्य इत्यादयः ते नरके पतन्ति. कस्मिन् नरके कः गच्छति इति तत्र you have options, you can apply for any place and then go kind of. So that is what is also, if you choose to do certain things, then what will be the consequence, that is to be known. तदर्थं पुराणानि अस्माकं उपदेशादिकं कुर्वन्ति. तत्र असत्पति गृहीत एवं कः कस्मिन् नरके गच्छति एकस्मिन् अध्याये सम्पूर्णम् एवम् उक्तम् अस्ति. ततः व्रतानां लोपः एते च अन्ये च नरकाः शतशोथसहस्रशः येषु दुष्कृतकर्माणः पच्यन्ते यातनागताः यथैव पापान्येतानि तथा अन्यानि सहस्रशः पापान्यपि विभिन्नप्रकाराः सन्ति भुज्यन्ते तानि पुरुषैः नरकान्तरगोचरैः वर्णाश्रमविरुद्धञ्च कर्म कुर्वन्ति ये नराः कर्मणा मनसा वाचा निरयेषु पतन्ति ते. This is the bottom line, that ultimately Parashara said, you have certain duties, certain things are done to you. If you violate that, you become liable for punishment, and that is in these kinds of different places. Adhashirobhir drishyante narakaihi divi devataha devaschapi adhomukhan sarvan adhah pashyanti narakan. So it's a very pathetic situation. One should not knowingly get into that. That is the Upadesha. Yate Panichalokesh. Aman, Bhuvapesh, Aman. Sarvam Tatra, Bhulokadharitame, Sarvam Uchate, Upari Niche, Uchate, reference point happens to be Bhu only. Like Sapta Vyahrtaya Asmabhir Uchante, Bhurvasva, the Uparishtaha. ये अस्माकम् इष्टाः यत्र अनुकूलं सुखं भवति अनुकूलं वातावरणं भवति तद् इष्टम् इत्यर्थः. इष्ट अनिष्टभेदः कस्माच्चित् अवधेः भवति. अवधिः भूलोके कर्मभूमेरेव अस्मादेव अस्मात् अपेक्षया एतदपेक्षया कुत्र अस्ति कथम् अस्ति इत्येव भेदः. अत्र मिश्रसुखम् अस्ति, सुखदुःखं मिश्रणम् अस्ति. कुत्रचित् केवलं दुःखं कुत्रचित् केवलं सुखम् अस्ति चेत् कुत्र कः गच्छति. गन्तुम् इच्छति इत्येकं गच्छति इत्यन्यत्. गन्तुम् इच्छति तु विद्यते. पुण्यस्य फलमिच्छन्ति पुण्यं नेच्छन्ति मानवाः इति व्यासः वदति. I don't want to do punya, but I want to get the result of punya. This is what people think. Papasya phalam nechanti, papam kurvanti yatnatah iti vadati. You don't want the phala of papa, but you do phala deliberately. Papa deliberately. This is what Vyasa says. That is why it gets you into difficulties. So yathartha jnanartham etad apekshitam. Evam rupena yavanto jantava swarge tavanto naraka ugasah. It is, if you take statistically, it is 50-50. Half are punyashalis, half are papashalis. This is the natural thing. Yavantaha janaha bhavanti sarge, tavantaha narake bhavanti ityartha. How does it matter? You have friends in both places. If somebody says it is immaterial, okay, you can. That is another way of looking at something. But then, what do you want to end up with? Evam rupena tatra prayashchittadibhi ete apahartamapi parihartamapi shakyante ityapi vadati. पापानाम् अनुरूपाणि प्रायश्चित्तानि यद्यथा तथा तथैव संस्कृत्य प्रोक्तानि परमर्षिभिः. ऋषीणाम् अनुकम्पा अस्ति, दया अस्ति. ते पश्यन्ति कः किं करोति, किं कृत्वा किं फलं लभते इति. अपि तु तेषाम् उपदेशादिना प्रायश्चित्तादिना तस्य परिहारमपि महर्षयः द्योतयन्ति. एतदपि पुराणेषु दृश्यते. तत्र प्रायश्चित्तान्यशेषाणि तपः कर्मात्मकानि वै यानि तेषाम् अशेषाणां कृष्णानुस्मरणं परम् इति अन्ततः तदप्युक्तं विष्णुपुराणे. अन्यत् किमपि करोतु वा मा वा
केवलं कृष्णस्य अनुस्मरणं यदा क्रियते यत् सर्वेषां पाप्मनां परिहाराय कल्पते तत्र उक्तं कृते पापे अनुतापो वै यस्य पुंसः प्रजायते प्रायश्चित्तं तु तस्य एकं हरिसंस्मरणं परम् इत्याद्युच्यते प्रातर्निशि तथा सन्ध्या मध्याह्नादिषु संस्मरन् नारायणम् अवाप्नोति सद्यः पापक्षयं नरः इत्याद्युक्तमस्ति। अतः एवं नरकविषये स्वर्गविषये तैः देयर वास् अ हेडिंग गिवन सो आई थॉट ओके तत्र एतदप्यस्ति वस्तुनि सुखदुःखत्वं नास्ति इट इज अवर एटीट्यूड एंड अवर टेंडेंसी दैट चेंजेस थिंग स्पष्टम् अत्र उच्यते तत्र मनः प्रीतिकरः स्वर्गः नरकः तद्विपर्ययः इति एवं वदति मनः प्रीतिकरः स्वर्गः नरकः तद्विपर्ययः नरकस्वर्गसंज्ञे वै पापपुण्ये द्विजोत्तम वस्तु एकमेव दुःखाय सुखाय ईर्ष्यागमाय च कोपाय च यतः तस्मात् वस्तु वस्त्वात्मकं कुतः वस्तुनि भेदः नास्ति कश्चित् केनचित् रूपेण पश्यति अन्यः अन्यरूपेण पश्यति एवं the perspectives can differ the feelings the attitudes can differ in the same thing can get to different places तदेव प्रीतये भूत्वा पुनर्दुःखाय जायते तदेव कोपाय यतः प्रसादाय च जायते even the family this can be seen पति पत्न्योर मध्ये पिता पुत्र्योर मध्ये कदाचित् सन्तोषः कदाचित् क्रोधः इत्यादि भवति वस्तु एकमेव भवति अपि तु विभिन्न सन्दर्भे विभिन्न कारणात् तर्हि वस्तुनि दोषः नास्ति अनुकूलं प्रतिकूलम् इति वस्तु किञ्चित् नास्ति there's no separate item called okay this is helpful this is hostile kind कथम् अस्माभिः तत्र वर्तनं भवति तदनुगुणं तत्र भेदः भवति अनुकूल प्रतिकूल भेदाः मनसा निर्णीयन्ते न तु वस्तुना इत्यपि सः वदति अतः मनसि तत्र तस्मात् दुःखात्मकं नास्ति न च किञ्चित् सुखात्मकं मनसः परिणामोऽयं सुखदुःखादिलक्षणः अतः ज्ञानमेव परं ब्रह्म ज्ञानं बन्धाय च इष्यते ज्ञानं मोक्षाय च इष्यते ज्ञानात्मकं इदं विश्वं न ज्ञानाद् विद्यते परम् इति तत्र एवं रूपेण So Guruvarya, so in number 46 it says Naraka Swarga Sanye Vai Papa Punye. That is Narakasya Anya Namah Papam iti. And that is so it's a different effect. The effect and cause are treated identically. One is the cause, other is the effect. Punyam Sargam Dapayate, Papam Narakam Gamayate. Tayoha, the Sambandha is there all the time. So you talk one in terms of the other. That is what it is. They take the name, that is what it is. This is going to be taken. There is one full 4.5 hours session about this karma theory, which actually deals with this particular question. How much control do we have? See, individual sovereignty versus supreme control. This is the kind of one book somebody wrote about 700 pages, one retired IAS officer. Then he started with 100 pages. He went on sending it to me. I was just giving comments. It went on growing. Then I said, nothing has changed from the beginning. Without the book also, the situation is the same. But you have spent so much time, it is good. Okay, some introspection has been done. You can write tomes, but what is important is how do we behave? How do we actually do? That is the ultimate thing. Books are not going to help you. Fine, it is not for lack of books or lack of stotras or lack of mantras, somebody is a papi. That is not the case. The issue is how much do we benefit from them? How much? That is, when चक्षुः यदा चक्षुषः शक्तिर्यदा नास्ति तदा सूर्यनमस्कारे बुद्धिर्भवति इत्युच्यते तथा न करणीयम् इत्यर्थः यदा सर्वं भगवद्दत्तं सम्यक् अस्ति योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयति अखिलशक्तिधरः स्वधाम्ना अन्यांश हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् इति ध्रुवः भगवन्तं प्रति स्तौति तत्र एवं वदति सः सञ्जीवयति अस्माकम् इन्द्रियादिकं सर्वं सञ्जीवनम् अन्तः प्रविश्य भगवान् करोति तस्य विस्मरणात् ते पुनः गृहीताः भवेयुः whether he withdraws or maintains that which is up to him not up to us यदा किञ्चित् काचित् शक्तिरस्ति शरीरे तर्ह्येव तस्य सम्यक् उपयोगः कार्यः श्वः किं भवति इति न कोऽपि जानाति अत एव तत्र जागरूकेण भाव्यम् इत्यर्थम् yes this issue is still going to continue till eternity there is no final word. See, it won't be satisfactory to some people. The answer exists. The question is, no, I expected a different kind of answer. It is, you go to an astrologer, you expect something. If you are not told that, you can change the astrologer. But here, such an option is not there. See,
If you don't like something, something is not palatable, you don't have a choice to change the source of that information. Locate is possible. So I have had experience in the aeronautics. Some pilots used to come and start giving some snacks in the aircraft. And I would say, okay, I have rectified this, come on, fly again. The pilots have some vested interest. They want to stay in Bangalore for some, let us say, shopping kind of thing. They come from Ambala, they come from Siliguri, etc. We say the aircraft is ready for flying, but they want it to be on record that there is some snack still left for their continuation. Then I used to say, if the pilot gives the snack a second time, change the pilot. This is what we used to do. See, we want to see our side is not wrong. It is your interest to mention that to your bosses. एवं तत्र जीवने तथा किञ्चित् अस्माभिः परिवर्तयितुं न शक्यते. परिवर्तनशक्तिरस्ति चेत् तर्हि तद्विषये चिन्ता कार्या. अत एव यथोक्तं यथा उद्दिष्ट उपदिष्टं तथा आचरणीयम् इत्येव. गुरुवर्य प्रश्नः अस्ति. हनुमान् चिरञ्जीवी इति उच्यते खलु. चिरञ्जीवी इत्युक्ते शरीरं न गच्छति वा? शरीरं तत्र शरीरस्य स्थानं यावत् कालं भवति इत्यत्र भेदः अस्ति. कस्यचित् 100 वर्षाणि भवन्ति मनुष्यमानेन. अपि तु मनुष्यमानेन केषाञ्चन लक्षादिवर्षमपि शरीरं तिष्ठति इति शृणुमः. कस्यापि शतायुषः अधिकं नास्ति. ब्रह्मणः मानेन मनुष्याणां माने बहवः कोटि संवत्सराः भवन्ति. ये बहुकालजीविनः, चिरशब्दस्य बहुकालम् इत्येव अर्थः. कल्पपर्यन्तं तत्र मध्ये कदाचित् प्रलयः भवति. दैनन्दिनप्रलयम् इत्यस्ति. दैनन्दिनप्रलयपर्यन्तं ये तिष्ठन्ति. तत्र चतुर्मुखस्य ब्रह्मणः दिनं रात्रिश्च, दिनसमयः कल्पकालः इत्युच्यते, रात्रिकालः प्रलयः इत्युच्यते. तत्तु दैनन्दिनप्रलयम् इति. दिनकाले, that is during daytime, Brahma creates things and he rests during the night time. So तत्समये एकः प्रलयः भवति. तत्र ब्रह्मा भवति, देवाः भवन्ति, अपि तु तेषां कार्याणि न भवन्ति. पुनः तत् प्रारभ्यते. They resume. Up to that end, कल्पान्तं यः तिष्ठति सः चिरञ्जीवी इत्युच्यते. अपि तु तत्रापि दैनन्दिनप्रलये केचन नश्यन्ति तावत् पर्यन्तम् इति. तदेव बहु दीर्घः कालः भवति. अतः तेषां चिरञ्जीवी इत्युच्यते. एवं ब्रह्मणोऽपि यदा 100 संवत्सराणि पूर्यन्ते महाप्रलयः इत्युच्यते. तदनन्तरं समष्टिसृष्टिरेव कार्य. तदेव उपनिषत्सु विचार्यते. महाप्रलये किमासीत्, पुनः सृष्टिः कथम् अभवत्, तत्र तत्त्वानां सृष्टिकार्ये अनन्तरं ब्रह्मणः शरीरः सृष्टव्यः, तदनन्तरं ब्रह्मा सृज्यते इत्यादि. किन्तु ब्रह्मणः कार्यकाले एव अवान्तरप्रलयकालाः भवन्ति. अवान्तरप्रलयकालपर्यन्तं यः कश्चित् तिष्ठति सः दीर्घजीवी. यथा जाम्बवत् विषये जाम्बवान् चिरञ्जीवी इति नोच्यते. चिरञ्जीविनां पट्टिकायां जाम्बवतः नाम नास्ति. तथापि जाम्बवानिव बहु दीर्घजीवी इति जनैः उच्यते. तन्नाम बहुषु युगेषु एकः आसीत् इत्यर्थः. कृतयुगादारभ्य चतुर्युगं पूर्णं केनचित् दृष्टम् इत्यादि. अतः सापेक्षिकं. दिस् इस् ए रिलेटिव् टर्म्. चिरञ्जीवी इस् ए रिलेटिव् टर्म् दट् इस् यूस्ड् कम्पेर्ड् टु मेनी अदर्स्. तत्र अभक्षः, वायुभक्षः इत्यादि शब्दाः प्रयुज्यन्ते. The one who drinks a lot of water compared to all others. Not that one can live only with water. One can live only with vayu, etc. What happens is compared to many others, compared to the norm, this is too big, too significant to be shown. Yes, he is now living only by air or only with water kind of. Similarly, Chiranjeevi, the Sharira can continue. See, Sharira can continue because if there is no Viruddhacharana, then there won't be Jara. Jara nabhavati tat shakyam. Ajaraihi rishibhihi bahukalam jiviyate. Tadeva ऋषयः दीर्घसत्रत्वात् दीर्घमायुरवाप्नुवन् इति मनुस्मृतिः वदति. तत्र प्राणायामस्य आधिक्येन शरीरस्य रक्षणं कर्तुं शक्यं. बहुकालं यावत् शरीरं विना विशरणं तिष्ठति, तत् शक्यते. तादृश ऋषयोपि बहवः सन्ति. तथा राजानः आसन्. दशरथादीनां 60,000 वर्षाणि आयुः इति रामायणे दृश्यते. अस्मदपेक्षया ते बहुकालं जीविनः इत्येव अर्थः. तावत्पर्यन्तं शरीरं तिष्ठति. शरीरं तेषाम् उपकरणं भवति. तत् चिन्ता नास्ति. Next time I will take up the Shraddha Vishaya. There is also one mention about this. Okay, Kshine Punyam Artilokam Vishanti. I think this we have already seen. Panchagni Vidyayam etad drishtam. Traividyamam. Tat Gitayam etad asti. Etad vakyam. Traividyamam somapaha putapapaha. Yajnai rishtva sargatim prarchayante. Te punyam asadhya surendra lokam ashnanti. Divyam divi deva bhogan. Te tam bhuktva sargalokam vishalam. Kshine Punyam Artilokam Vishanti.
evam trayi dharmam anuprapannaha gatagatam kamakamaha labhante. This just tells you there is a cycle of the birth and death. Even if you go to Swarga, achieve the Devananda, still there is going to be Yada Punya is Kshina. That karma ends, then Punaha Martilokam Vishanti. This cycle, this is of course taken from there. Next, of course, I have mentioned about Shraddha ritual. So next class I will take up about the Shraddhas, Shraddha per se. What is Shraddha? Why do we do? Why should it be done? Kind of. So that is necessary, and of course there are also some slides I have made. So we'll also use them. The document also will be used. Some cases I put them in this one. Some of course in the there are points that to be remembered kind of. Then I put it. So next time we'll go for that. So I can stop it today here. ధన్యవాదాలు గురువర్య.